सप्रसन्नलीनस्य परस्वमहेश्वरः सञ्चं सायुधं शक्तियुक्तपरिवारसमेत श्रीमहागणपतये नमः। ओम हरि सत्यनारायण पूजा संकल्पं च करिष्ये मम पार्थसमस्त दुरित अक्षय द्वारा श्री परमेश्वर प्रीत्यर्थम समस्त दुर्दक्षे द्वारा श्री परमेश्वर प्रीत्यर्थम करिष्यमाणस्य कर्मणः सत्यनारायण पूजा कालस्य महासंकल्पं च करिष्ये। ओम सुबे सोमने मूर्त्याख्यं त्रिपुरार्थे स्वेदोराविल्पे अवैशन्द्रन् वाष्टां श्रीवैजमद्विवर्षपदगण्डे मेरुदक्षिणवर्तिनोत्तमाने विहारे राजशक्ति संसारामदि नाम संवत्सरे षोडक्षत्र स्वयं एवं विष्णुनिष्ठामश्यां सुदो बुधवासरे तातां शुभक्षत्र एवं विष्णुनिष्ठामश्यां सुदो ओम श्री गोत्रोद्बन्न विष्णुगोत्रोद्बन्नस्य अश्विनी नामधेयस्य अनंत कृष्ण नामधेयस्य कर्कट नक्षत्र केटा नक्षत्र कर्कट वृक्षराशि जातस्य अभय शिव नामधेयस्य जन्मदिवसे श्री यस्य यजमानस्य सकुटुम्बस्य क्षेमधरि विजय आयुर आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं च करिष्ये। ओम श्री गोत्रोद्बन्नस्य शिवगोत्रोद्बन्नस्य अप्पाजिगौडा नामधेयस्य अंशादेवी नामधेयस्य पूर्वभाद्र नक्षत्र कुंभराशि जातस्य ध्रुवा नामधेयस्य रेवती नक्षत्र मीनराशि जातस्य चैत्र नामधेयस्य मूला नक्षत्र धनुराशि जातस्य विनीता नामधेयस्य सौडम्बस्य क्षेमधरि विजय आयुर आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं श्री सत्यनारायण पूजा काले संकल्पं च करिष्ये। ಏನೇನು ಆಗಬೇಕು ಅದೆಲ್ಲ ಕೇಳ್ಬಿಟ್ಟು ನಮಸ್ಕಾರ ಮಾಡಿ गोत्रोद्बन्नस्य आंग्लसगोत्रोद्बन्नस्य कृष्णमूर्ति नामधेयस्य पुष्य नक्षत्र कर्कट राशि जातस्य रोहिणी नक्षत्र वृषभ राशि जातस्य प्रमिला नामधेयस्य मृगशिरा नक्षत्र ऋषभ राशि जातस्य अक्षिता नामधेयस्य श्रवण नक्षत्र मकर राशि जातस्य राघवेन्द्र शर्मा नामधेयस्य स्वाति नक्षत्र तुला राशि जातस्य संप्रीत नामधेयस्य सकल कुटुंबस्य क्षेमधरि विजय आयुर आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं शीघ्रमे संतान भाग्य सिद्ध्यर्थं श्री कृष्ण परमात्मा परिपूर्ण अनुग्रह प्राप्त सिद्ध्यर्थं च करिष्ये। गोत्रोद्बन्नस्य शिव श्री महाविष्णु परिपूर्ण अनुग्रहार्थे मौर्णिमासिकां तिथियो श्री सिद्ध्यर्थं च करिष्ये। गोत्रोद्बन्नस्य विष्णुगोत्रोद्बन्नस्य विजयकुमार नामधेयस्य जीवा नामधेयस्य विनोद नामधेयस्य शालिनी नामधेयस्य ज्योतिलक्ष्मी नामधेयस्य सत्यम्मा नामधेयस्य सर्वडम्बस्य क्षेमधरि विजय आयुर आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं सकल मंगल व्याप्यार्थं श्री आरोग्य प्राप्ति सिद्ध्यर्थं धनवंतरी स्वामी परिपूर्ण अनुग्रह प्राप्ति सिद्ध्यर्थं पूजात्मकं च करिष्ये। ओम प्रतियोमर्विषये सुल्तान गुरुमोदे विदा प्रतियाद विष्टात्रतारयमं पवित्रं दुर्शासनम् ओम कलशे मुखे अन्य शुद्ध समाचार मूले रात्रो प्रभु मध्य मात्रकानां षण्मुख कुशोदोषाद सत्व विभूषणजन अंगे च कलसाम समाचार मायाद देव उजत्तम कृताक्षयार्ग गंगे च यमुने सैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जल सन्निधिं गुरु। आत्मप्रोक्षणं समर्पयामि स्थलप्रोक्षणं समर्पयामि पूजाद्रव्याणि प्रोक्षणं समर्पयामि सर्वप्रोक्षणं च करिष्ये।
पंचलोक बालक भुजार्थमं च करिष्ये एवं माड्बिडि ಒಂದೇ ಸರಿ ನಿವೇದ್ಯ ಕೊಡ್ತೀನಿ ನಿಮಗೆ ಚಾಪೆ ओम गणान्त्वा गणपतिं मामे कङ्गवेनामस्तवस्तमं ज्येष्ठराजं प्रणाम प्रणस्वदान शृण्वन्मोदिवेक्षि सिद्धासाधनं ओम संतं सायं सवस्त्रत्युक्तवासमेद गणपति लोकपालं ध्यानं समर्पयामि आवाहयामि अविसाव्यामि पूजयामि ओम वरदाय वरदविवर्गे नमः ब्रह्मकर्म नमस्ते अस्तलम्बोधराय एकदन्ताय विघ्नाष्टे सुसुदाय श्री वरदमूर्तये नमः अदिफिल पण्डित अपने ओम श्री वरदगणपतये नमः गणपतये नमः ओम संतं सायं भक्तिवत्र परिवार समेत विष्णु लोकपालं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम ब्रह्मेज्ञं प्रदं पुरस्तात् विश्वदे सुसुविनामगसात्यामाशसाच्योनिमस्नवग ब्रह्मणे नमः ओम श्री संतं सायं भक्तिवत्र परिवार समेत विष्णु लोकपालं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम विष्णु वीक्षकर्मेन्द्रं समटवासंसरे विष्णु रडनमश्री विष्णु पडामश्री विष्णु संजनेद्य विष्णु सस्य विष्णु दुर्वसी वैष्णवश्री विष्णुवेन्द्र ओम श्री विष्णुवे नमः ओम रुद्राय नमः संतं सायं परिवार समेत रुद्रलोकपालं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि यादे एतन्मष्टमस्ते मृष्टमे मृडवस्ते भवादे रणगोश्वेश्वरे यदवदायन रुद्रमडाय नमः रुद्राय नमः कालाय नमः अलविकर्णाय नमः बलविकर्णाय नमः बलाय नमः बलप्रदमानाय नमः सर्वभूतदमनाय नमः अघोरेभ्यो अघोरेभ्यो गौरवरुद्रेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते अस्तु रुद्रेभ्यः ओम रुद्राय नमः ओम गौरीये नमः शंखं शायदं अग्निपुत्र परिवार समेत गौरी लोकपालं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते ओम श्री नारायणी देवी नमः गौरी नमः शरणागतिनार्थपरित्राणपरायणे सर्वस्यार्थदेवी नारायणी नमोस्तुते ओम नारायण्यै नमः ओम रोगाणा शेषाणा भगंसि दुष्टादुष्टादिकामान् सकलान् प्रयन्ति ओम श्री गौरी नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै नमो नमः ओम गौरी नमः ओम सर्ववादवशं त्रिलोकेश्वरी एवमेव दिव्याकार्यात्मस्मत्वैति विनाशनम् ओम श्री गौरीयै नमः ओम सर्व ओम ज्ञाननामपि सेदांसि पदीस्य बलदाकृक्षमोगाय महामाया प्रयच्छति महामाया स्वरूपिणी महागौरीयै नमः पुष्पपूजां समर्पयामि गणेशादि पंचलोक पूजार्थं धूपदीपं ओम दशांगं गुब्लं वेदं श्वने चमनावरं कवि लाराय संरक्षं धूपोयं प्रियगदं ಒಂದು ಬಟ್ಟೆ ಕಡೆ ಇರಿಸ್ಕೊಳ್ಳಿ दशांगं समर्पयामि दीपं दर्शयामि दीपान्तरे निवेद्यार्थे ओम वर्वशोम तस्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् वर्षान् जाम्यमृतसमृतमशे ओम प्राणाय स्वाहा ओम बाणाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा ब्रह्मणिक आत्मात्व कदलीफलं निवेद्यं समर्पयामि मध्ये अमृतवाणीं समर्पयामि ताम्बूलं प्रकीर्तितं ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं येम पीदंभागसो अनन्तप्रदं पल्यम् उपचान्दिं प्रयच्छमे हिरण्यगर्भदक्षिणां समर्पयामि इंद्रादि अष्टदिक् बालदेवताभ्यो नमः पंचलोक पंचलोक बालदेवताभ्यो नमः तृप्तिरस्तु नीराञ्जनार्थे नीराञ्जनार्थे कर्पूर नीराञ्जनं सरस्वतीं कल्पयामि आत्मस्तुतिं कल्पयामि नीराञ्जनार्थे कर्पूर नीराञ्जनं पंचलोक बालदेवताभ्यो नमः कर्पूर नीराञ्जनार्थे देवरक्षां धारयामि मनुष्यान् रक्षां धारयेत् अस्मिन् मण्डले अधिदेवता प्रत्यदेवता सहिताय आदित्यग्रहं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि आसनं समर्पयामि आदित्यादिदेवताभ्यो नमः आसनं समर्पयामि ओम सत्येन्द्र सवर्तमानो निवेशेन मर्तमर्तं च हिरण्येन सरितारधेनो देवो यादि गुणो भक्षन् अग्निन्दोदं वर्णि मघावतारं विश्ववेदसं अस्य यज्ञकृष्णं शेषमीशे विश्वति विष्णुनां निष्क्रियद्वयमया यज्ञं भागमेरुराजस्भोजाय यजमानः सन्तो अधिदेवता प्रत्यदेवता सहिताय आदित्याय नमः ओम
अस्मिन् मण्डले अधिदेवता देवता सेवाय शोभकरकं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम अभ्याय समेदेवं विश्वदो सोमवर्ष्यं भव शंकरे शोम अब्रवीदन्त विषाणि पेश गौरी विमाले सालिनी दक्षेणवदी वदी सा सरस्वती अष्टावदी नवदी बभूषो सकक्षप्रमो योमन् अधिदेवता देवता सेवाय चंद्राय नमः ओम अंगारगाय नमः ओम अस्मिन् मण्डले अधिदेवता देवता सेवाय अंगारगाय नमः ओम अग्निर्मूर्तात् देवदेवमयम् आवां वेदां सजिन्वदे निवेशने ज्ञान सर्वसत्प्रदाय क्षेत्रस्य पदाव्यां विदेजन जामसि कामश्रवणं वृडदिशते अधिदेवता देवता सेवाय अंगारगाय नमः ओम श्री बुधाय नमः अस्मिन् मण्डले अधिदेवता देवता सेवाय बुधकरकं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम उद्भुत स्वाग्नि परिचाकरेण मिष्टाभूते संसमृतमेन जय वनगरन्दमेदं विष्णुवीचक्रमे समुड वसांसरे विष्णु रडारवशे विष्णु वडामशे विष्णु संचरित विष्णु सस्य विष्णु दुर्मसे वैष्णवशे विष्णुवेद्वा अधिदेवता देवता सहिताय बुधाय नमः ओम श्री प्रगस्पते नमः अस्मिन् मण्डले अधिदेवता देवता सहिताय गुरुग्रहं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम श्री गुरुवे नमः ओम गणेशो यदि ऋणं ते चित्रं परस्तादे विषमदे सुरुसो वेण आवग सावत्यामवर्ष साक्षोनिमसन्दवग ओम श्री प्रगस्पतये नमः ओम श्री शुक्राय नमः अस्मिन् मण्डले अधिदेवता देवता सहिताय शुक्रग्रहम् आवाहयामि स्थापयामि पूजयामि आसनं समर्पयामि ओम शुक्राय मानवे वर्तो यमशाक्नेश भूतं यो दैत्यानि मनुष्याजनदित्वाना जुगादे इंद्राणि नास्ति प्रतिमगेशरं नास्च रासमतिभगं इंद्रं वैश्वो तस्वति अवामगे जान्यप्यग अस्वो मगामस्तकेवलग अधिदेवता देवता सहिताय शुक्राय नमः ओम श्री शनीश्वराय नमः अस्मिन् मण्डले अधिदेवता देवता सहिताय शनीश्वराय नमः ओम षण्णो देवीर्विष्टया भवन्ति वेदये सव्यो रविश्रवन्दनः प्रजापदे तत्तुदे तन्नो विश्वो जातानि परिता बभूव यत्कामासदे जुम्मादन्तो स्वयं श्यामदयोरैना सीतांगिरोपे विक्रमे स्वदेनः आत्ममण्डलद अविसासा वसन्त सेना राजाना विशाष माधवक्षक अधिदेवता देवता सहिताय शनीश्वराय नमः ओम राघवे नमः अस्मिन् मण्डले अधिदेवता देवता सहिताय राघवग्रहं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि आसनं समर्पयामि सर्वोपचारं समर्पयामि ओम गयानचित्राबोधि सदोर्तोगया षष्ठवर्तो यमो ब्रह्मचक्रनि सन्मादनं पुनः विरज ब्रह्मस्वर्ण रुद्राबन्धा तत्त्वं विश्वं जीव मृत्युक्तः अधिदेवता देवता सहिताय राघवे नमः ओम केतवे नमः अस्मिन् मण्डले अधिदेवता देवता सहिताय केतुग्रहं ध्यानं समर्पयामि आवाहयामि स्थापयामि पूजयामि ओम केतुगणन केतो विषमरियो वैश्य समुजत प्रजायत ब्रह्मदेवानां पदवी गवीनां ऋषिभ्राणां विश्व मृगानां स्वस्तिदावानां शोभदेवन् सा चित्रत्वे चित्रत्वयोदां चन्द्रारिं गुरुवीरुं मृगन्धुं चन्द्रार्धोणसग अधिदेवता देवता सहिताय केतुभ्यो नमः इति आदित्यादि नवदेवताभ्यो नमः पुष्पपूजां समर्पयामि धूपदीपं निवेद्य ओम दशांगं गुगलं वेदं शिवन्दिं च मनोरं कविलारायं धूपोयं प्रीतं धूपमाप्रावयामि साञ्जं त्रिवर्ति समायुक्तम् अग्निना योजना मम ग्रहाणां मङ्गलादीपं तिम्रोक्यतिम्रावकं धूपदीपं दर्शयामि धूपदीपान्तरे निवेद्यार्थे ओम परमेश्वरं तत्सौरेण्यं तन्तो देवसतीमहि धियो यो नः प्रचोदयात् सत्यं तेन वर्षान् जाममृतसमर्दर्शे ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम धनाय स्वाहा सवनाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणिक आत्मात्वा कदलीफलं निवेद्यं समर्पयामि मध्ये अमृतवाणी समर्पयामि ताम्बूलं प्रीतिदां ताम्बूलं समर्पयामि रण्यगर्भस्थं यम पीडं वासो अनन्तमृतं वल्यं उपचान्द्यं प्रयच्छमे रण्यगर्भदक्षिणां समर्पयामि ओम श्री आदित्यादिनवदेवताभ्यो नमः सुप्रदो सुप्रसन्नो अभिष्टवर्धो भवन्तो सत्या सन्ति यजमानस्य कामाः सरस्वतीं कल्पयामि आत्मसिद्धिं कल्पयामि सर्वसिद्धिं च करिष्ये निराञ्जनार्थकर्पूर निराञ्जनम् आदित्याय नमः अंगाराय नमः शुक्राय नमः चन्द्राय नमः बुधाय नमः गुरुवे नमः शनीश्वराय नमः राहुवे नमः केतवे नमः केशवाय नमः नारायणाय माधवाय नमः त्रिविक्रमाय नमः वामनाय नमः शीर्षाय नमः ऋषिकेशाय नमः प्रणवाय नमः दामोदराय नमः कर्पूर निराजनं दर्शयामि निराञ्जनात् देवरक्षां धारयामि मनुष्यां रक्षां धारयेत् ओम श्री इंद्रादि अष्टदिक् बालदेवताभ्यो नमः ओम इंद्राय नमः संगम सायुधं सुप्तिपुत्रवाल समेत
इंद्रलोक बालगंगानं समर्पयामि आवाहयामि सावयामि पूजयामि ओम इंद्राय नमः ओम शंकंसाय नमः त्रिपुर समेत अग्नि बालगंगानं समर्पयामि आवाहयामि सावयामि पूजयामि यमाय नमः शंकंसाय नमः त्रिपुर समेत यमदिक बालगंगानं समर्पयामि आवाहयामि सावयामि पूजयामि ओम निरुत्यै नमः शंकंसाय नमः त्रिपुर समेत निरुत्तिक बालगंगानं समर्पयामि आवाहयामि सावयामि पूजयामि वरणाय नमः शंकंसाय नमः त्रिपुर समेत नित्यं भक्ति बालगंगामि आवाहयामि सावयामि पूजयामि वरणाय नमः शंकंसाय नमः त्रिपुर समेत वरणदिक ध्यानं समर्पयामि आवाहयामि सावयामि पूजयामि वायुवे नमः शंकंसाय नमः त्रिपुर समेत वायुदिक बालकं ध्यानं समर्पयामि आवाहयामि सावयामि पूजयामि ओम कुबेराय नमः शंकंसाय नमः त्रिपुर समेत ओम कुबेरदिक बालकं ध्यानं समर्पयामि आवाहयामि सावयामि पूजयामि ईशानाय नमः ईशानाय नमः शंकंसाय नमः त्रिपुर समेत ईशानदिक बालकं ध्यानं समर्पयामि आवाहयामि सावयामि पूजयामि इंद्रादि अष्टदिक बालक देवताभ्यो नमः आसनपादेव पाद्यम आभरणं समर्पयामि यज्ञं वेदानं समर्पयामि अक्षरां समर्पयामि वेदात्मकं समर्पयामि समर्पयामि गन्धानं धारयामि गन्धपुष्पैः समर्पयामि ओम श्री इंद्रादि अष्टदिक बालक देवताभ्यो नमः धूपम् ओम दशांगम कुबलं वेदम शिगंधे चमणवरम काव्ये नारायण धूपयमृगलां धूपमाक्रापयामि आंगं त्रिवर्त्य समायुक्तं अग्निना योजना मम ग्रहाणां मंगलदीपं ग्रहाणां मंगलदीपं दर्शयामि ओम निवेदयाते कदलीफल निवेद्यं च करिष्ये ओम परवशो ओम तत्सुरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् सत्यं तेन वशाञ्जानामृतं समस्तर्षि ओम प्राणाय स्वाहा ओम बाणाय स्वाहा ओम दानाय स्वाहा समानाय स्वाहा वरुणाय स्वाहा माणिकात्मत्वा कदलीफलं निवेद्यं समर्पयामि ताम्बूलं प्रियविदां ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्थं यमपीरं भागसो अनन्तवर्णमल्यम् उपचारं प्रयच्छामि हिरण्यगर्भदीक्षां समर्पयामि इंद्रादि अष्टदिक बालकदेवताभ्यो नमः सुप्रदो सुप्रसन्नो अभिष्टवर्धो भवन्तु नीराजनात्ते कर्पूर नीराञ्जनम् ओम इंद्रादि अष्टदिक बालकदेवताभ्यो नमः सुप्रदो सुप्रसन्नो अभिष्टवर्धो भवन्तु सत्यासन्तु यजमानस्य कामाः ಎಲ್ಲರಿಗೂ ಅಪ್ಡೇಟ್ ತೋರಿಸ್ಬೇಕು ಸರ್ ओम अत्योरोक्ते ओम विष्णुष्टामिष्यां सुद्धो शुभ नक्षत्रे रासोजातस्य निर्गुणः अस्य वेक्काळि अंबिका यजमानस्य सावलम्बाणां क्षेमदेवी विजय विजय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं समर्थ दुर्दोपस्मरणार्थं सर्ववत्सान्ति स्फूर्व सकल मनोरथ सिद्ध्यर्थं यदा सत्ये सत्यनारायण पूजात्मकं च करिष्ये ओम नीलवर्णं पीतवस्त्रं ध्यायेत् श्रीवत्सबोधिनं गोविदं गोकुलानन्दं ब्रह्मात्मै पूजितं ओम सत्यनारायण स्वामिने नमः ध्यानं समर्पयामि आभागे गुणातीतं सत्यनारायणं प्रभुं लोकनाथं त्रिलोकेशं कस्तुभावर्णमणिं सत्यनारायण स्वामिने नमः आभाग्यामि सावयामि पूजयामि ओम सर्वेन्द्राणि श्रोता चिक्वकण युवत्य सरं सिनं ओम क्षीरोदोषेषसायिने परमात्मने धर्मादिचारणं वेदेदं रत्न सिंहासनं वरं श्री सत्यनारायण स्वामी नमः आसनार्थे अक्षतां समर्पयामि व्यक्तव्यक्तस्वरूपाय ऋषिकेशपदे नमः मया निवेदितो भक्ताय अयज्ञेयं प्रतिगिर्गिदां सत्यनारायण नमः आद्यर्घ्यं समर्पयामि नारायण नमस्ते नरकर्णोदारक वाद्यं गृहाण देवेशो मम सौभाग्यं वर्तेग सत्यनारायण स्वामी नमः पादवाद्यं वाद्यं समर्पयामि मंत्र यस्य अस्वारे सर्ववरं स्वं नरेदं कल्पितं देवं संध्यावं दिव्य सत्यनारायण स्वामी नमः आचमनीयं समर्पयामि स्थानं पंचामृगेन्द्रनादेवेशो गृहाणपुरुषोत्तम अनानादसत्वाञ्जलीर्वाण प्राणदिप्रिया ओम सत्यनारायण स्वामिने नमः स्थानं समर्पयामि स्थानान्तरं यज्ञोपवीतवस्त्रम् ओम वेदसुप्तसमायुक्ते यज्ञसमसमन्विते स्वर्णप्रदे देववासवी प्रतिविद्यां सत्यनारायण स्वामी नमः
वस्त्रयुग्मं समर्पयामि ब्रह्म विष्णु महेन्द्रतीर्थं ब्रह्मसूत्रकं तेन यज्ञोपवीतेन वेदां कमलावती श्री सत्यनारायण स्वामी नमः यज्ञोपवीतदानं समर्पयामि श्रीकण्ठं सन्दनं दिव्यं गन्धर्घ्यं च मनोहरं श्रीलेखं श्रेष्ठं सन्दनं प्रीतिदां सन्दनं समर्पयामि मल्लिकादि सुगंधि माजाति प्रभो मया यदे पूजार्थं पुष्पाणि विगतम् ओम श्री देवी भूदेवी समेत सत्यनारायण स्वामी नमः आवाहयामि पूजयामि ओम सर्वोपचारान् पुष्पम् अक्षतान् समर्पयामि ओम श्री सौभाग्यदायिनी महालक्ष्मी अनुग्रहार्थे रंगनायकी अष्टोत्तरं कुंकुमार्चनां च करिष्ये ओम लक्ष्मी मुन्नाडिये வைக்கலாம் सर्वमंगलमांगल्ये शिवे सर्वार्थ साधके ಆಗದಾ ओम सर्वमंगलमांगल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते नारायण्यै नमः ओम श्रीं श्रीयै नमः ओम लक्ष्मी नमः लाय नमः देव्यै नमः मायाय नमः आत्माय नमः लाय नमः बद्मे सेताय नमः वर्णाय नमः दिन्ये नमः गंगजाय नमः बप्रियाय नमः नित्योष्टाय नमः धाराय नमः पद्माणिन्ये नमः हिरण्यवर्णाय नमः ऋण्ये नमः अर्घाय नमः चंद्राय नमः हिरण्मये नमः आदित्यवर्णाय नमः शूर्वाय नमः सिनाद प्रबोधिन्ये नमः राधामध्याय नमः देवाधिष्ठाय नमः स्वर्णरजस्राजाय नमः गन्धवाराय नमः दुरादर्शाय नमः दर्भेग्ने नमः कार्यशिन्ये नमः पिङ्गलाय नमः सर्वभूतानां ईश्वर्ये नमः ये मालिन्यं कं ज्योत्स्मिताय नमः पुष्करण्ये नमः ज्वलन्त्ये नमः नामिन्ये नमः सूर्याय नमः सुवर्णाय नमः मात्रे नमः विष्णुवत्यै नमः हरिप्रियाय नमः अधरारे नमः पुष्करण्ये नमः गङ्गाय नमः वैष्णवे नमः हरिवल्लभाय नमः श्रेण्याय नमः अन्यप्रकाराय नमः नावीनालाय नमः विश्वप्रियाय नमः देव्यै नमः लक्ष्मी नमः वराय नमः रमाय नमः पद्मालयाय नमः पद्मास्ताय नमः पुष्टाय नमः गन्धर्वसेविताय नमः आसारण्ये विद्याय नमः श्रीदेव्यै नमः चन्द्रसोदराय नमः वरोगाय नमः मृगसुदाय नमः लोकमात्रे नमः अमृतोद्भवाय नमः सिद्धजाय नमः सात्विक्ये नमः सीताय नमः मंदमहिष्ये नमः इंद्राय नमः वृंजजनने नमः दात्रे नमः साच्युताय नमः देवभूजिताय नमः दुग्धाय नमः वैरोचन्ये नमः गौरी माधवे नमः अच्युत वल्लभाय नमः नारायणे नमः राजलक्ष्मी मोगिन्ये नमः सुरसुन्दर्ये नमः सुरसेव्याय नमः सावित्र्ये नमः संपूर्ण इष्टके नमः सत्ये नमः सर्वदुःख हराय नमः आरोग्यकारिण्ये नमः सत्कलात्रिकाय नमः संपत्करे नमः जयत्रे नमः सत्यानाथ प्रदाय नमः इष्टदाय नमः विश्वासस्थलालयाय नमः वारागे नमः वाराचिदाय नमः धर्माज्ञाय नमः सत्यसंकल्पाय नमः सच्चिदानंद विग्रहाय नमः धर्मदाय नमः दानदाय नमः सर्वकामदाय नमः मोक्षदाय नमः सर्वदृशैंगर्ये नमः सर्वभीष्ट बलप्रदाय नमः ओम श्री रंगनायकै नमः ओम रंगनायकी समेत रंगनाथ स्वामिये अरंगनाथ स्वामिये नमः कुंकुमार्चनं समर्पयामि अद धूपदीपं निवेद्यम् ओम दशांगं कुलं वेदं सुगन्धिं च मनोहरं कविलारायणं धूपोऽयं मृगान् धूपमाक्रापयामि साञ्जं त्रिवर्त्य समायुक्तम् अग्निना योजना मम ग्रहाणां मङ्गलादेवं चिरोक्तप्रभं धूपदीपं दर्शयामि धूपदीपान्तरे निवेद्यार्थे ओम पुरस्सदगं ओम परपशुवन्तसूरेण्यं भर्गो देवस्य धीमहि धियो यो नः सत्यं तेन वर्षान् जामवृतमर्तमषे ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम समणाय स्वाहा ब्रह्मे स्वाहा मणिगात्मत्व कल्लीफलं निवेद्यं सर्पे मध्ये अमृतपानीयं समर्पयामि ओम श्री महालक्ष्मी नमः ताम्बूलं प्रकृतिदां ताम्बूलं समर्पयामि हिरण्यगर्भगर्भस्तम्यं पीनं भावसरणं बच्चादें परेच्छमे हिरण्यगर्भदक्षिणां समर्पयामि ओम श्री महालक्ष्मी देवी नमः नैवेद्यं तत्तिरस्तु सरस्वतीं कल्पयामि आत्मस्तुतिं कल्पयामि सर्वसिद्धिं च करिष्ये निराञ्जनार्थे कर्पूरनीराञ्जनम् ओम नमस्ते च महामाये श्रीविडे सर्वोजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते ओम श्री महालक्ष्म्यै नमः कर्पूरनीराञ्जनं दर्शयामि निराञ्जनार्थे देवरक्षां धारयामि अदे ओम श्री सत्यनारायण महाविष्णु प्रीत्यर्थे विष्णु सहस्रनामं
पुष्पपूजात्मकं च करिष्ये विष्णु सदस्य नामवली ओम शुक्लांबरधरं विष्णुं सदानंद सर्वजं प्रसन्नवदनं ध्यायेत् ओम यशस्वरकादाय वृषाते वरसं निद्रम्नानन्दं विश्वक्षेणान्तमाश्रये व्यासं विष्णुनद्दानं चक्रे पत्रं कल्मसम्पदः सर्ववन्दे सदादन्तवनं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णुवे नमो वै ब्रह्मणे वासिष्ठाय नमो नमः विकाराय सत्याय नित्याय परमात्मने सदयरूपाय विष्णुवे सर्वजिष्णवे यशस्मरणमात्रेण जन्म संसारबन्धविमुक्तये तस्मै विष्णुवे प्रभविष्णवे ओम वैशंपाय नवाच षड्व धर्मान शेषान पावनान सर्वता यक्षानराम मुनेर्वाग्वासा यक्षरावाच किमेनं देवदेवं किमत्यागं बाणन्दवरत्नमनासुभं गोधर्म सर्वधर्माणां धर्मोऽधिगतो मोदकं जवन्मुच्यते चन्द्रमारवन्दादि भीष्मो वाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सदवन्दनाम सहर्षेण वर्षोत्तिदान्तमेव सर्वाय नित्यं भक्ताः प्रजमव्यगं ध्यायान् सुदन्तरस्य च मानसमेव जानादिनं विश्वं सर्वलोकमहेश्वरं लोकाध्यक्षं सुदन्तनित्यं सर्वदुःखोदिगोबोधं ब्रह्मण्यं सर्वधर्माभ्यं लोकानां कीर्तिवर्धनं लोकनाथमगन्बोधं सर्वभूतभवत्वं येष मे सर्वधर्माणां धर्मोऽधिगतमोदयेत् भक्तिमुदरेकाचं सुरेक्षेन्द्रस्य परमं व्योमगद्ये च परमं व्योमगद्वरमं व्योमगद्वरं व्योमरायणं परमं व्योमरायणं पवित्राणां पवित्रं च मंगलानां च मंगलं दैवतं देवतानां च बोधानां व्यक्तगयः सर्वाणि बोधानि भवन्यानि गावमि यस्मिन् प्रलयं ज्ञानिपुनिरेवाभ्यगच्छे दस्य लोकपुराणस्य जगन्नाथस्य भवते विष्णुर्नामस्य विष्णुमे शृणुभोपयावयं ज्ञानि नामानि गौणानि विख्यातानि महात्मने ऋषिवरेतानि तानि वैश्यामि बोधे विष्णुर्नामस्य श्रवेदो व्यासो भगवान् ऋषिः सन्मानस्वदेव भवान् देवी सद अमृतं सुद्भवान् देवी नन्दन हृदयं तस्य सा निच्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि विष्णुं पुरुषोत्तमम् अस्य श्री विष्णुदेवसहस्रनाम सहस्रमहामन्त्रस्य श्री वेदव्यास भगवान् ऋषिः अनुष्ठचन्द्रः परमात्मा श्रीमन् नारायणो देवता अमृतां सुद्भवो प्रणवदेवीजं देवी नन्दनष्टे शक्तियुद्गुणो सोवणे देवी ब्रह्म मन्त्रः शङ्करं नन्दिकीजं सगानवन्तरस्त्रं रदान्तपाणिर्षेप्येनेत्रं त्रिशामकसमये देवचम् आनन्दं परब्रह्मणि सुदर्शनकाले दिग्बन्धनात् श्री विश्वरूपै ध्यानं श्री महाविष्णु प्रीत्यर्थे सहस्रनाम जपे विनियोग ध्यानं क्षीरेदन्वत्प्रेमिलसैकैतैमतिगानां मालाब्धस्फटिकमेतपरमोतिकर्मण्डिताङ्गः शुभ्रैरभैरभैरुक्तभैरविषये आनन्देनानदावृता शङ्खपाणिर्मुकुन्दः गोपादयसर्वतन्त्रसौर्योपनेत्रे कर्णाभ्यासर्वश्रेणोस्तेमूर्तिगे अन्तस्तरं व्यस्मं विश्वं सतुर्भोगि गन्धर्वदैत्ये चित्रं रम्युदयेशं त्रिगुणोष्टं विष्णुमीशं नमामि शान्ताकारं भुजक्षेणं पद्मनाभं सुरेशं विश्वाधारं कनकवर्णं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलं ध्यानगम्यं वन्दे विष्णुवरं सर्वलोकैकनाथं नमः समस्तानां भूतानां आदिभूतानां उपकुले अनेकरूपरूपदा वे ॐ संगचक्रं सकेतमण्डलं सकेतवर्षं कृतं सारवासस्तुजौस्तुतं नमाविष्णुं सत्साचतुर्जं छायायां पार्याश्चेयमिषाशिनोपरि आशिनामदाश्याममायादाक्षामणं कृतं चन्द्रादानं सर्वं शिवत्वं दिलवक्षं रुक्मणे सत्यभामाभ्यां सहितां कृष्णमाञ्चरे कृष्ण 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 अद सगर्षणं ಇನ್ನೂರು ನಿಲ್ಲಿಸಿದೆ 5 ಜನ ಇದ್ದಿರಲಿಲ್ಲ ಪಟ್ಕೊಂಡು ಈ ಕಡೆ ಬರುತ್ತೆ ಓಂ ಈಶ್ವರನಲ್ಲಿ ಓಂ ವಿಶ್ವಾಯ ವಿಷ್ಣವೇ ನಮಃ ವಶಿಷ್ಠಾರಾಯ ನಮೋ ಬೋಧವೇ ನಮಃ ಬೋಧಕೃತೆ ನಮೋ ಬೋಧವೃತೆ ಭಾವಾಯ ನಮೋ ಆತ್ಮನೇ ನಮೋ ಬೋಧವಾಣಾಯ ನಮೋ ಆತ್ಮನೇ ನಮೋ ಪರಮಾತ್ಮನೇ ನಮೋ ಮುಕ್ತಾನಾಂ ಪರಮಾವಧೇ ನಮೋ ಅವ್ಯಾಯ ನಮೋ ಪುರುಷಾಯ ನಮೋ ಸಾಕ್ಷಿಣೇ ನಮೋ ಕ್ಷೇತ್ರಜ್ಞಾಯ ನಮೋ ಅಕ್ಷರಾಯ ನಮೋ ಯೋಗಾಯ ನಮೋ ವೇದಾಂತೇತ್ರೇ ನಮೋ सर्वाय नमः सर्वाय नमः देवाय नमः तारवे नमः बोधवे नमः ज्ञानिवे
दात्रे नमो दातद्वाय नमो प्रमेयाय नमो केशाय नमो पद्मनाभाय नमो प्रवेणं विषयं नमो नवे नमो दर्शवे नमो सर्वष्टाय नमो सर्वदाय नमो ध्रुवाय नमो अग्रगाय नमो दातुदाय नमो कृष्णाय नमो लोकिताक्षाय नमो प्रदाताय नमो प्रबोधाय नमो गुणात्मने नमो पवित्राय नमो परस्मै मंगलाय नमो ईशानाय नमो प्राणाय नमो ज्येष्ठाय नमो श्रेष्ठाय प्रजापते नमो रण्यगर्भाय नमो गोपाय नमो पादवाय नमो सुदनाय नमो ईश्वराय नमो गुणाय नमो दमिने नमो मेधवे नमो विद्रवाय नमो ग्रहाय नमो नमः दुरादर्शाय नमो दुराज्ञाय नमो देवे नमो महात्मने नमो देवनाय नमो दर्शनाय नमो सर्वणे नमो वीरवेसे नमो प्रजापते नमो मध्य नमो संवत्सराय नमो व्यालाय नमो प्रज्ञाय नमो सर्वदर्शनाय नमो जय नमो सर्वेश्वराय नमो सिद्धाय नमो सिद्धे नमो सर्वधने नमो अच्युताय नमो मधुरे नमो महात्मने नमो सर्वविदिसुताय नमो वसवे नमो मनोनसे नमो सत्याय नमो स्वात्मने नमो संविधान समाय नमो मंदरिया क्षणं क्षणमुने नमो चलते नमो रुद्राय नमो बोधसे नमो प्रभवे नमो वजुनाते नमो ओम तत्से नमो हृदय नमो सत्सदन्वे नमो वरोगाय नमो पादसे नमो सर्वाय नमो सर्वदे नमो पाणवे नमो मंजरिणाय नमो जनार्दनाय नमो वेदाय नमो वेदविदे नमो व्यांगाय नमो वेदांगाय नमो वेदविदे नमो गवे नमो ग्लोवत्यक्षाय नमो सुलत्यक्षाय नमो तद्मत्यक्षाय नमो सुदानन्दाय नमो पण्यं सद्युगाय नमो सद्रुक्षाय नमो सद्विजाय नमो बालकृष्णाय नमो भोजनाय नमो गोप्रे नमो जगदीशाय नमो जगदीशाय नमो ननाय नमो जयाय नमो जयत्रे नमो हे नमो नरस्वे नमो वेन्द्राय नमो वामनाय नमो ब्रह्मस्वे नमो अगय नमो ससे नमो मोचिदाय नमो मदेन्द्राय नमो संग्रहाय नमो दुर्गाय नमो ददात्मने नमो नियमाय नमो नियमाय वेद्याय नमो वैद्याय नमो सदाय नमो राज्ञाय नमो माधवाय नमो मनवे नमो मदेन्द्राय नमो मायाय नमो काय नमो बलाय नमो जयमाय जयमाय तेमाय जय नमो अनित्य जय नमो श्रीमदे नमो अमे आत्मने नमः हरिदेवाय नमः ईश्वराय नमः वर्धते नमः श्रीनिवासाय नमः सदानंदाय नमः निरुद्धाय नमः सर्वानंदाय नमः गोविन्दाय नमो गोविन्दाय मणिजय नमः दानाय नमः वंशाय नमः वर्णाय नमः भजवद्भाय नमः रणवद्भाय नमः सुभद्राय नमः पद्मनाभाय नमः प्रजापते नमः हरे नमो नारायणमेव सेवाय नमः विष्णु प्रचोदयात् महाविष्णुवे नमः ओम नारायणाय वासुदेवाय देवी तन्नो विष्णु प्रचोदयात् ओम सत्यान सत्यरागमायणं विशालमानि विशालं सर्णेनं वासस्पदेन मुरादेनं मुग्रण्येनं रामण्येनं सेवदेनं जयनं नेत्रेनं स्मीरणायनं सरस्वतीनं विश्वात्मनेनं सर्वक्षायनं सर्वदेनं मात्मनेनं वर्धात्मनेनं समृद्धात्मनेनं सुहृत्तायनं अग्नेयं मणिमूलायनं दीर्घायनं सुप्रसुतानं आत्मनेनं विश्वदेनं विश्वदेनं जयनं जातवेनं जगेनं नारायणं नारायणं लैंगायनं प्रमेयात्मनेनं विष्टानं श्रीदेनं सुदेनं सिद्धरंगल्पायनं सुदेनं सिद्धायनं सिद्धायनं जगेनं शिवायनं विष्णुनेनं शिवभटनेनं मत्तदायनं दायनं मणं विद्यायनं विद्यायनं सुजानं दुग्धायनं भग्नेनं महेन्द्रायनं वासदायनं वसवेनं नैरूपायनं प्रभूपायनं सुविष्टायनं नमो मोजसेन्द्रायनं प्रात्मनेनं आनन्दायनं वेदायनं सुपदक्षदायनं मन्त्रायनं चन्दानं सुवेनं गालदेनं दानं सुपायनं मणवेनं सुरन्दायनं वेक्षुदायनं उदयनं जयस्वेनं नमोन्मारा प्रमाणं पदवेनं नारायणं मानायनं अणकायनं नमकृतेनं कामकृतेनं कान्दायनं कामायनं नमप्रदायनं प्रवेनं विवर्धयतेनं विवर्धायनं नैवायनं वासनायनं दरजायनं दरुपायनं जितेनं नन्दितेनं इष्टायनं इष्टायनं श्रीगण्ठिनं इष्टायनं इष्टायनं गौरदेनं गौरदेनं मंत्रेनं भगवं महीधरायनं अच्युतायनं प्रदिदायनं प्राणायनं प्राणदायनं वायुवायनायनं अम्बुद्धायनं अधिष्ठायनं प्रमुद्यायनं प्रतिष्ठायनं स्कन्दायनं स्कन्दधरायनं दूर्यायनं परदायनं वायुवायनायनं वासुदेवायनं ब्रह्माण्डं मादिदेवायनं धरायनं वासवायनं धारणायनं धारायनं शूरायनं सौरेयनं जनेश्वरायनं नमोलायनं सदवस्दायनं पद्मनेनं पद्मनिवेशनायनं पद्मनाभायनं गोविन्दाय गद्वद्भायनं छत्रपतिं महादेवं रुद्रायनं प्रतात्मनेनं महाक्षायनं माडध्वजायनं मध्वायनं सुरवायनं भीमायनं समयज्ञायनं अविरवेणं सर्वकर्णक्षण्यायनं लक्ष्मणदेनं नित्ययानं योगिदायनं मार्गायनं यदवेनं दामोदरायनं सारायनं महेन्द्रायनं महाभागायनं वेगवदेनं मन्दायनं स्वामनायनं देवायनं सुरेश्वरायनं धर्मेश्वरायनं कारणं गद्रेनं मेरद्रेनं गाडायनं मोगायनं व्यासायनं व्यासदायनं सुस्तायनं रामायण रामायण रामायण
विष्णु प्रचोदयात् महाविष्णवे नमः। ओम नारायणाय मे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। ओम नारायणाय नमः सत्यवतां श्रेष्ठाय धर्मदाय धर्मोत्तमाय नमः वैकुंठाय नमः पुरुषाय नमः प्राणाय नमः प्राणदाय नमः प्राणमाय नमः प्रलय नमः गणनाय नमः व्याप्ताय नमः वाय नमः पदक्षय नमः पृथ्वे नमः सदर्शनाय नमः कालाय परमेश्वराय परिग्रहाय नमः। ओम रुद्राय नमः संवत्सराय नमः दक्षाय नमः विश्वरामाय नमः विश्वदक्षिणाय विश्वधराय स्थावरस्थानाय नमः वरुणाय नमः विजयव्याय नमः अत्ताय नमः अनात्ताय नमः वै नमः अनिर्वणाय नमः कृष्णाय भोये नमः धर्मयुवाय नमः मागाय नमः नक्षत्रने नमः नक्षत्रने नमः शवाय नमः शावाय नमः सामय नमः ज्ञाय नमः ज्ञानम तद्वेन सद्राय नमः सदा वदे नमः सर्वदर्शिने नमः अध्यात्मने नमः धन्याय ज्ञानयोद्धात्मने सदाय नमः सुगाय नमः चौष्माय नमः सुभाषाय नमः सुगदाय नमः चन्द्रे नमः नवराय नमः सदगोदाय नमः प्रभावे नमः नमः सुवर्णाय नमः स्वानाय नमः व्यापिने नमः नैरात्मने नैरुक्तने नमः सराय नमः सराय नमः तत्सने नमः रत्नार्पाय नमः नैश्वराय नमः धर्मोदे नमः धर्मोदे नमः धर्मणे नमः सदे नमः अक्षरस्यै नमः सदे नमः अक्षराय नमः जात्रे नमः श्रीराम स्वेनं विदात्रे नमः प्रदक्षिणाय नमः हस्तिने नमः नमः बोधमहेश्वराय नमः आदिदेवाय नमः महादेवाय नमः देवेशाय देववृदे नमः गुरवे नमः उत्तराय नमः भवदे नमः गोत्रे नमः ज्ञानगम्याय नमः वरदाय नमः सर्वभगवते भक्त्रे नमः गोविन्दाय नमः गोरे दक्षिणाय नमः सोमाय नमः वरदाय नमः सोमाय नमः पुरुषाय नमः तमाय नमः विनाय नमः जयाय नमः सत्यसन्धाय नमः दाचार्याय नमः सत्त्वामदे नमः जीवाय नमः विनाय नमः वन्दाय आमित विक्रमाय नमः वनिदे नमः अनन्तात्मने नमः जयाय नमः अनन्ताय नमः जयाय नमः अक्षयाय नमः शोभाय नमः नेत्राय नमः नवदाय नमः अनन्ताय नन्दाय नमः नन्दाय नमः नन्दत्मने नमः विक्रमाय नमः ऋषये नमः वल्लाचार्याय नमः दाङ्गाय नमः देवदेवाय नमः श्रीमदाय नमः दाक्षाय नमः शृङ्गाय नमः देवमहाराय नमः गोविन्दाय नमः श्रीणाय नमः गाङ्गीय नमः ज्ञानं कबीराय नमः गणाय नमः बुद्धाय नमः चक्रविदाधराय नमः वेदिसे नमः वेदांगाय नमः वज्राय नमः कृष्णाय नमः कृष्णाय नमः शंकर्षणाय नमः अच्युताय नमः वारुणाय नमः वारुणाय नमः पुष्कराय नमः पुष्कराक्षाय नमः मनसे नमः महदे मग्ने नन्दिने नमः निनिमालायदाय नमः आदित्याय नमः ज्योतिरादित्याय नमः जय जय नमः वैश्वने सुरमणे मंडलस्वे नमः दारुणाय नमः त्रिलोकदाय नमः व्यासाय नमः सदय नमः योनिसे नमः सर्वे समगाय नमः सांगाय नमः निर्वाणाय नमः वेजाय नमः देशविषयाय नमः दाय नमः सामाय नमः संदाय नमः निष्ठाय नमः सान्देय नमः पराय नमः सुभांगाय नमः संदाय नमः श्रेष्ठाय नमः कुंदाय नमः पुरेशाय नमः गोविदाय नमः गोवदे नमः गोपे नमः वर्षाभाक्षाय नमः श्रीमते नमः ओम नारायणाय तन्नो विष्णु प्रचोदयात्। ओम ऋषभाक्षाय नमः ऋषभप्रियाय नमः निवर्तने नमः रुद्रात्मने नमः शिवशब्दे नमः शिवमूर्ते नमः शिवाय नमः शिवसहस्रे नमः श्रीवासाय नमः श्रीपदे नमः श्रीमदाम्बराय नमः श्रीधराय नमः श्रीधराय नमः श्रीनिवासाय नमः श्रीधरे नमः श्रीवर्णाय नमः श्रीधराय श्रीहराय नमः श्रीशुद्धे नमः श्रीविद्याश्रयाय नमः शिवाय नमः वाङ्गाय नमः सदन्ताय नन्दे नमः ज्योति गणेश्वराय नमः जिदात्मने नमः हृदयात्मने नमः सद्यते नमः सच्चिदानन्दनाय नमः साक्षाय नमः ईशाय नमः सदसुताय नमः भूषाय नमः भूषणाय नमः बोधये नमः अशोकाय नमः लोकनाथनाय नमः चिस्मादे नमः अर्चिताय नमः कुम्भाय नमः शिवात्मने नमः चवदाय नमः देवताय नमः प्रमाण बालने नमः सौरे नमः सुराय नमः लोकात्मने नमः लोकेशाय नमः केशवाय नमः केशविने नमः हरे नमः नामदेवाय नमः कामबालाय नमः कामये नमः गान्धाय नमः गदाय नमः वीराय नमः अनन्ताय नमः अनन्ताय नमः नारायणाय ब्रह्मणे नमः ब्रह्मणे नमः ब्रह्मवर्तनाय नमः ब्रह्मदे नमः ब्रह्मणाय नमः ब्रह्मणे पुण्यकृत्ये नमः नामाय नमः नवजवाय नमः राय नमः सुदेशे नमः सुप्रदाय नमः संप्रदाय नमः सुदेवाय नमः वसुदेवाय नमः विष्णुदेवाय नमः अभिषेक नमः सुदेवाय नमः सद्गुरुदेवाय नमः सत्वदेवाय नमः पारायणाय नमः सुदर्शनाय नमः श्रेष्ठ सद्दिभाषाय नमः सुरामनाय नमः वदवासाय नमः वसुदेवाय नमः सुभासुदेवाय नमः
धर्मग्नि नमः धर्मदाय नमः धर्मदाय नमः धर्मदाय नमः राजदाय नमः शिवके नमः वाग्देव नमः मणिमूर्ते अनेक मूर्ते नमः यक्ताय नमः सदा मूर्ते नमः सदा नमः गाय नमः गाय नमः चवाय नमः गाय नमः ये नमः तदे नमः ये पदाय दत्तवाय नमः लोक बंधवे नमः लोकनाथाय नमः दवाय नमः तवत्सलाय नमः स्वर्णाय नमः वांगाय नमः रांगाय नमः रामके नमः शमाय नमः ज्ञान नमः दाचय अचलाय नमः चलाय नमः वाणिज्य नमः नाय नमः अन्याय नमः लोक स्वामिने नमः लोक द्रवते नमः देसेन वेदने अन्याय नमः संजीवे सन्मय दराय नमः देजो ऋषभाय नमः देजराय नमः सर्वशास्त्रनाय नमः प्रगृहाय नमः निगर्गाय नमः यज्ञाय नमः निगर्गाय नमः दावजाय चतुर्भुते नमः चतुर्भागाय नमः चतुर्योगाय नमः चतुर्देह नमः चतुर्मणे नमः चतुर्भावाय नमः चतुर्विदे नमः एकपदे नमः समावर्ताय नमः वर्तात्मने नमः दुर्जाय नमः दुर्विक्रमाय नमः दुर्लभाय नमः दुर्गमाय नमः दुर्गाय नमः दुरावासाय नमः दुराग्ने नमः दुर्भगाय नमः लोकशारंगाय नमः दुर्योधाय नमः दुर्मणे नमः गुणे नमः दुर्मणे नमः तथा गुणोद्भवाय नमः सुंदराय नमः सुंदर गंधर्वाय नमः लोचनाय नमः ओम नारायणाय नमः वासुदेवाय नमः तन्नो विष्णु प्रचोदयात् ओम विष्णुवे नमः विष्णुवे नमः विष्णुवे नमः ओम शुलोचनाय नमः आर्काय नमः अरुणे नमः दिने नमः जयन्ताय सुप्रियावते नमः सर्वविंदवे नमः शौर्याय नमः सर्वाईश्वराय नमः महारदाय नमः आरदाय नमः उदाय नमः आदिदेव नमः उदाय नमः उद्धराय नमः उद्धराय नमः आदिन्याय नमः आनन्दमादिनाय नमः मदाय नमः सर्वांचाय नमः सर्वतोमुखाय नमः सुलभाय नमः शुभ्रदाय नमः सिद्धाय नमः चतुर्दावनाय नमः प्रभुराय नमः आश्रदाय नमः आत्मनिर्वदनाय शैक्षाचदे नमः सुद्धाय नमः सुद्धाय नमः सद्दावनाय नमः मुक्ति नमः सद्यलोकाय नमः आनवे नमः उर्वदे नमः निर्गुणाय नमः मगदे नमः मद्रदाय नमः सर्वत्राय स्वासाय नमः भगवंसाय नमः सर्वधनाय नमः प्रभुवे नमः यादिनाय नमः योगिने नमः योगिशाय नमः सर्वकामदाय नमः अयर्माय नमः सर्वनामाय नमः सामाय नमः सर्वनाय नमः पारिवाहनाय नमः तटोदराय नमः द्वैताय नमः अट्टाय नमः नारायणाय नमः राजदाय सर्वाय नमः नेत्रे नमः नियमाय नमः सद्वदे नमः साध्वयाय नमः साध्याय नमः सद्धर्मपरायणाय नमः विप्राय ये नमः आनंदाय नमः राजदाय नमः योगिनाय नमः यादिनाय नमः जयसे नमः सूर्याय नमः स्वस्तिदाय नमः स्वस्ति कृते नमः स्वस्ति कृते नमः स्वस्ति कुजे नमः स्वस्ति दक्षिणाय नमः रुद्राय नमः गणेय नमः शेखरे नमः ब्रह्मणे नमः सिद्धाय नमः सिद्धाय नमः सत्साय नमः सतीनाय सत्रिगाय नमः विराय नमः गौरवाय नमः दक्षिणाय नमः दक्षिणाय नमः शैवनामराय नमः विद्वान्मय विधवयाय नमः निर्णय यतनाय दुराणाय नमः दुष्कृते पुण्याय नमः स्वप्नासनाय नमः राग्ने नमः दक्षिणाय नमः साध्याय नमः जीवनाय नमः योगिनाय नमः आनन्दरूपाय नमः दक्षिणाय नमः जीवनाय नमः सत्राय नमः पुष्पकाशाय प्रजाय नमः गुरुदेवाय नमः सदाचार्याय नमः गुरुणाय नमः प्राणाय नमः प्राणाय नमः परमाय नमः तत्विदे नमः एकात्मने नमः जन्म उत्तराधिकाय नमः भवस्तरे नमः दाराय नमः सत्रे नमः नमः विजयाय नमः देवते नमः विजयाय नमः ज्ञानाय नमः ज्ञानाय नमः देवते देवते नमः विज्ञाने नमः दुर्जय नमः यज्ञ साधनाय नमः यज्ञ विज्ञान मानताय नमः आनंदाय हरिओम नमः संजाय नमः गदाधराय नमः गदाधराय नमः शौर्याय नमः सर्वप्राणाय प्रदाय नमः ओम नमस्ते ओम वनमाली गदेशांगे शंखे चक्रे जरंधरे श्रीमन्नारायण विष्णु वासुदेव वरषद वनमाली गदेशांगे शंखे चक्रे जरंधरे श्रीमन्नारायण विष्णु वासुदेव वरषद इदं कीर्तनस्य देशत्वात्मनः नाम सरस्य दिव्यानामशेषणवर्गीर्तितं या इदं नित्यं यत्पर्गीर्त्येते नासको प्राप्नोत् किञ्चिलो मानवेनां गौरवणसंस्त्रियो जीवोदो तन्सुत्रमाणवात्मार्थे प्राप्नोत् धर्मवर्ताति सात्तमाप्नोत् कामोत्याम्याराब्धिकाजप्रदाम्
भक्तिमानस स्तोत्राय शंभासदेवस्य नाम्नां प्रकीर्तेत यस्यां प्राप्नोति विपुलां ज्ञाति ब्रह्मज्ञानं श्रीमाप्नोति श्रेयां प्राप्नोति उत्तमं नामयं गौसनं वीर्यं तेजश्च विद्यते भक्त्यारोगते विप्लववान् गुणान्वितः रोगान्तमुच्यते रोगद्बन्धे मुच्यते वन्दनान् मुच्यते वेदास्तु मुच्यते रावणावतः दुर्गान्तरात्मान् सुनन्दनां सृष्टिभक्ति समन्वितः वासुदेवस्य मार्ताय वासुदेवरायणं सर्वोपनिषत्त्वात्माय ब्रह्मसदाननं वासुदेव भक्तानां समं विद्यते वसते जन्ममृत्युचरा व्याधिभयं नैवोपजायते एवं स्थिरं नद्याः सिद्धाभक्ति समन्वितः योगद्वासुरोन्ति श्रीविद्ये न कृतो नामाचर्यं न लोपा न सुभमति भवन्ति कृतापुण्यानां भक्तानां पुरुषोत्तमे प्रियो चन्द्राङ्गिनक्षत्रं पूर्णगात्री वासुदेवस्य वीर्याणि दुरादिमगात्मनः गन्धर्वं यज्ञेन्द्राक्षं च त्रैवतेशं विष्णुं च सहस्रम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजं बलवन्ति वासुदेवमात्यापक्षेत्रं क्षेत्रक्षेत्रमेव च सर्वाकाणामाचारं परिपदं परिपदाचारो प्रमोदर्मस्य प्रभुष्ठद ऋषिरोपधरो देवो भगाभूतानि दातवः जङ्गमाजङ्गं जगं जगन्नारायणोद्भवं योगाज्ञानं तदा साम्यं वेदशास्त्राणि विज्ञानं यतस्सर्वं जनार्दनात् ये विष्णुभगवद्भूतप्रदं व्याप्यपुदात्मभूदेशं इमं स्तव भगवतो विष्णु व्यासयत्यदं वडेदेच्छेदनं च विशेषमगन्ध्यं जगद्प्रभुं वदन्ति विष्कराशुनद्यानि प्रवन्नद्यानि नमिते अर्जुन उवाच क्रीडालक्ष्यपद्मनाभसरोत्तमं भक्तानां तद्भावजनार्दनात् भगवान् उवाच यो मम नाम सविष्णां सत्त्वमिच्छति माण्डवे यशोगं मे तेन श्लोकेन सदैव सदैव नमयति व्यास उवाच वासनाशास्त्रे विश्वसन्त्यगत्रयं सर्वभूतनिवशोषि वासुदेव नमोस्तुते ओं नमयति पार्वती उवाच केने पयेन विष्णुनाम श्रीषमण्डितमण्डितेन यदां प्रभो ईश्वर उवाच श्रीरामे राममनोरमेश कृष्णनामदत्तुल्यं रामनामवरानन ओं रामनामवरानन ओं नमयति ओं राम रमेति तमय राममनोरमेश कृष्णनामदत्तुल्यं रामनामवरानन ओं रामनामवरानन ओं नमयति ओं श्री राम रामेति तमय राममनोरमेश कृष्णनामदत्तुल्यं रामनामवरानन ओं श्री रामनामवरानन ओं नमयति ब्रह्मोवाच नमस्ते सर्वमूर्ते सर्वपादाय सर्वनामने पुरुषाय सत्य सहस्रकोटियुधाय नमः सहस्रकोटियुधाय ओं नमः संजय उवाच यत्र योगेश्वर यत्र पात्रतत्र तद्विजयकोटितमः श्री भगवान् उवाच यं जनपरिवास्ते तेषां विद्याविद्वानं योगशिवं भगवत्प्रजं परित्रागण्यसाधनां संभवामि युगे युगे आत्माविष्णुश्रीचा परेषु वैदेषु वर्तमान संकीर्तनारायण सप्तभद्रं तोदुःखो सुविनोवन्तो ओम श्री विष्णु सहस्रनामंत्रे ಧೂಪದೀಪಂ ನಿವೇದ್ಯ ಅದೇ ಮಾಡ್ಬಿಡ್ತೀರಾ ಒಂದೇ ಸಲ ಕದಾ ಶ್ರವಣಾರ್ತೆ ಕದಾ ಶ್ರವಣಾರ್ಥಂ ಚ ಗರಿಷ್ಯಾಮಿ ಇನ್ನೊಂದು ಬೆಂಚ್ ನೀವು ದೇವರ ಕೂಡ கதை சொல்றாங்களே உட்காந்து இங்கே தான் வச்சுக்கிட்டீங்க ओम क्लीं ब्रह्मीरं महावीरं ज्वलन्तं सर्वतोमुखं नारसिंहं भीषणं भद्रं वक्तुं नमाम्यहम् ओम श्री नारसिंहस्वामिने नमः ओम आसनं समर्पयामि
पादयोर्पाद्यं समर्पयामि अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि ओम मुखे आचमनीयं समर्पयामि वर्षात्मक्षदां समर्पयामि गुरुदात्मक्षदां समर्पयामि गन्धशोभने गन्धां समर्पयामि गन्धपुष्पैः अक्षदां समर्पयामि ओम श्री लक्ष्मी नरसिंह स्वामिने नमः ओम क्लीं ब्रह्मवीरं महावीरं चरन्तं सर्वतोमुखं नारसिंहं भीषणं भद्रं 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 नमाम्यहम् ओम ನೀವು ಕಲೆ ಹೋಗಿ ಮಾಡ್ಕೊಳ್ಳಿ ನಾನು ಒಂದೊಂದಕ್ಕೂ ನೈವೇದ್ಯ ಕೊಡ್ತೀನಿ ನೈಮಿಷಾರಣ್ಯ ವಾಸಿಗಳಾದ ಸಮಸ್ತ ಋಷಿಗಳು ಒಂದು ಕಾಲದಲ್ಲಿ ಪೌರಾಣಿಕೋತ್ತಮರಾದ ಭೂತ ಮಹರ್ಷಿಯನ್ನು ಕುರಿತು ಎಲೆ ಮನೆಯುವುದನ್ನೇ ಯಾವ ವೃತ್ತಾಚರಣೆಯಿಂದ ಅಥವಾ ಯಾವ ಪತ್ನಿಯಿಂದ ಅಭಿಷೇಕವನ್ನು ಹೊಂದಬಹುದು ಆ ಸಮಸ್ತವನ್ನು ಕೃತಿಯಿಂದ ಹೇಳಬೇಕೆಂದು ಪ್ರಾರ್ಥಿಸಿದರು ಸೂನಕರು ಶೂನಗಾದಿಗಳನ್ನು ಕುರಿತು ಎಲೆ ಮನೆಗಳನ್ನ ಆಯ್ಕೆಯಿದೆ ओम नरसिंहाय नमः सिंहाय नमः सिंहाय नमः लय नमः सिंहाय नमः देवाय नमः स्तंभाय नमः लोचनाय नमः उदय नमः सूर्याय नमः महावीराय नमः शंकराय नमः हरि वल्लभाय नमः चक्रदेव पूज्याय नमः जयाय नमः अव्याय नमः सत्यंतराय नमः परब्रह्मणे नमः अघोराय नमः गरुडब्रह्माय नमः ज्वालामुखाय नमः ज्वालामानि निर्मलाय ज्वालाय नमः प्रभुर्णिलाक्षाय नमः सकर्षाक्षाय नमः दुर्दिशाय प्रतापनाय नमः आदमशाय नमः पुण्याय नमः नन्दो विजयनमः राग्निने नमः सुदित्तिकाय नमः सदाशिवाय नमः रुद्राय नमः अवत्राय नमः बालभद्राय नमः सुभद्राय नमः गरालाय नमः गरालाय नमः गदाक्षाय नमः सर्वभद्राय नमः वैरावणाम्बराय नमः देव्याय नमः अम्बाय सर्वचतुर्भुजे नमः मोहस्राय नमः सहस्रदाय नमः व्यूढाय नमः श्रेष्ठाय नमः स्कन्धाय नमः चन्द्राय नमः सर्वसिद्धे नमः जनार्दनाय नमः आनन्दाय नमः भगवते नमः स्थूलाय नमः अम्बाय नमः रवराय नमः ब्रह्मन्द्रेयरूपाय नमः सर्वेन्द्रियधारणाय नमः अव्याय नमः परमानन्दाय नमः कालज्योतिः नमः गवाय नमः भक्ति वत्सलाय नमः अव्यय अव्यक्ताय नमः स्वभक्ताय नमः सुलभाय नमः सुषे नमः लोकनायकाय नमः सर्वाय नमः सर्वाय वत्सलाय वीराय नमः दाराय नमः सर्वाजन भीमाय भीम पराक्रमाय नमः देवप्रियाय नमः नूताय नमः पूजाय नमः अग्रदेव परमेश्वराय नमः शिवस्वसे नमः श्रीवासाय नमः ऋग्वेदाय नमः शंकर्षणाय नमः वेदाय नमः विक्रमाय नमः आत्मने कालाय नमः सर्वेश्वराय नमः विश्वम्भराय नमः सिद्धिपाराय नमः अच्युताय पुरुषोत्तमाय नमः जाशाय नमः अक्षयाय नमः देव्याय नमः वडमाल्याय नमः प्रगम्भणाय नमः गुरुवे नमः लोकगुरुवे नमः श्रेष्ठे नमः वरस्मै जोषी नमः परमाय नमः ओम क्लीं ब्रह्म महावीरं सर्वतोमुखं नारसिंहं भीषणं भद्रं मृत्युं नमामहं नारसिंहस्वामिने नमः नानाविधब्रह्मवक्त्राय पुष्पं समर्पयामि धूपदीपं निवेद्यार्थे धूपदीपं निवेद्यार्थे दशगां वेदं सुगन्धिं च मनोहरं कविदाराय सम्पच्छं धूपोऽयं प्रियविदां धूपमाग्रापयामि साञ्जं ಒಂದು ಕಥೆ ಆಮೇಲೆ ಕೊಡ್ತೀನಿ दशांगं कुकुलं वेदं श्वेते च मनोरं प्रकाराय संपच्छं धूपोऽयं प्रियविदां धूपमाग्रापयामि साञ्जं निवृत्ते समायुक्तं अग्निना योजनामम गरुडानां मङ्गलदेवं तिमिरोक्तकरालं दीपं दर्शयामि दीपान्तरे निवेद्यार्थे पुरस्सस्तग ओम वर्षशों प्रसरेणं भर्गो देवस्य धीमहि ओणं प्रचोदयात् विद्याञ्जामं प्रसमर्थनुषे ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम समानाय स्वाहा ब्रह्मणे स्वाहा मणिगात्मात्वा करलीवलं नैवेद्यं सर्पयमध्ये अमृतवाणीं समं ताम्बूलं ताम्बूलं समर्पयामि हिरण्यगर्भस्थलमें पितं भावसानन्दप्रदं बलिमुच्चानं प्रदक्षिणां समर्पयामि ओम श्री नरसिंहस्वामिने नमः नैवेद्यं सज्जयामि नैवेद्यं सज्जयामि कल्पयामि आत्मसिद्धिं सरस्वतीं च हरिष्ये ओम नारायणाय देवासेवाय तन्नो विष्णु प्रचोदयात् ओम क्लीं ब्रह्मवीरं महावीरं सर्वतोमुखं नारसिंहं भीषणं भद्रं मृत्युं नमामि नारसिंहस्वामिने नमः कर्पूर नीराजनं दर्शयामि नीराञ्जनार्थे देवरक्षां धारयामि मनुष्यां रक्षां धारयात् कला श्रवणार्थे नैवेद्यं आयता ಒಂದನೇ ಓಂ ಕಥಾಶ್ರವಣಾರ್ಥ ನಿವೇದ್ಯಂ ಓಂ ವರ ವಿಶ್ವಾಂತ ಸೋನೇಯಂ ತತ್ಮೋ ದೇವಸದೇಮಯೇ ದಿಯೋ ಯೋ ನಮಃ ಪ್ರಚೋದಯಾತ್ ಸತ್ಯಂ ತೇನ ವರ್ಷಾಂಜಾಮ್ಯ ಅಮೃತಸ್ವರತೋಷೇ ಓಂ ಪ್ರಾಣಾಯ ಸ್ವ ಓಂ ಪ್ರಾಣಾಯ ಸ್ವ उदानाय स्व समनाय स्व प्रणय स्व मणिगात्मत्व कदलीफलं नैवेद्यं समर्पयामि मध्ये अमृतपानं समर्पयामि ताम्बूलं प्रियविदां ताम्बूलं समर्पयामि हिरण्यगर्भदक्षिणं यक्षितं भावसानन्दमृतं फलपञ्चादिं प्रयच्छामि हिरण्यगर्भदक्षिणां समर्पयामि ओम सत्यनारायण स्वामिने नमः नैवेद्यं सज्जयामि सरस्वतीं कल्पयामि आत्मशुद्धिं कल्पयामि सत्यनारायण अष्टोत्तर सदनामावलिः अन्य मार्गं
सत्यदेवाय नमः सत्यात्मने नमः सर्वभूताय नमः सत्यपुरुषाय नमः सत्यनारायण नमः सत्यनारायण नमः सत्यसाक्षिणे नमः सत्यभवाय नमः सत्यसंभवाय नमः सत्यप्रभवे नमः सत्येश्वराय नमः सत्यकामिने नमः सत्यपवित्राय नमः सत्यमंगलाय नमः सत्यसंकल्पाय नमः सत्यकल्पाय नमः सत्यप्रजापतये नमः सत्यविरूपाय नमः सत्यसिद्धाय नमः सत्यच्युताय नमः सत्यवीराय नमः सत्यबोधाय नमः सत्यधर्माय नमः सत्याय नमः सत्यसंतुष्टाय नमः सत्यवाराय नमः सत्यवाराय नमः सत्यपूर्णाय नमः सत्यौषधाय नमः सत्यसाश्वताय नमः सत्यप्रवर्तनाय नमः सत्यगुरुवे नमः सत्यज्येष्ठाय नमः सत्यश्रेष्ठाय नमः सत्यविक्रमणे नमः सत्यधर्मिणे नमः सत्यमेधसे नमः सत्यदेशाय नमः सत्यगर्भवे नमः सत्यकालाय नमः सत्यवत्सलाय नमः सत्यवत्सवे नमः सत्यबोधाय नमः सत्यरुद्राय नमः सत्यब्रह्मणे सत्यमृदाय नमः वेदांगाय नमः सत्यसदात्मने नमः सत्यवागुत्रे नमः सत्यसुसे नमः सत्याच्युताय नमः सत्येन्द्रियाय नमः सत्यशंकाय नमः सत्यस्वर्गाय नमः सत्यवेदाय नमः सत्यनियमाय नमः सत्यवेद्याय नमः सत्यशंकल्पाय नमः सत्यभीषाय नमः सत्यमायाय नमः सत्यमोहाय नमः सत्यसुरानंदाय नमः सत्यसागराय नमः सत्यरसे नमः सत्यसिंहाय नमः सत्यमृगाय नमः सत्यलोकपालकाय नमः सत्यस्थिराय नमः सत्यौषधाय नमः सत्यबालकाय नमः सत्यधनुधराय नमः सत्यपूज्याय नमः सत्यवाक्याय नमः सत्यगुरवे नमः सत्यन्याय नमः सत्यसाक्षिणे नमः सत्यसंवर्ताय नमः सत्यसंवर्ताय नमः सत्योर्मे नमः सत्यविश्वे नमः सत्यशीघ्राय नमः सत्यानन्दसुधाय सत्यादि सत्यादिशिखाराय नमः सत्यज्ञाय नमः सत्यसारथिराजाय नमः सत्यश्रीपादाय नमः सत्यविद्याय नमः सत्योदराय नमः सत्यहृदाय नमः सत्यकमलाय नमः सत्यनालाय नमः सत्यहस्ताय नमः सत्यभागिने नमः सत्यजिह्वाय नमः सत्यमुखाय नमः सत्यमुष्टाय नमः सत्यनासिकाय नमः सत्यश्रोत्राय नमः सस्ये नमः सत्यसरसे नमः सत्यमूढाय नमः सत्याम्बराय नमः सत्याभरणाय नमः सत्यायुधाय नमः सत्यश्रीवल्लभाय नमः सत्यगुप्ताय नमः सत्यदुत्ताय नमः सत्यामपराधराय नमः सत्यामारयाय नमः सत्यगर्गरूपिणे सत्यानारायण स्वामिने नमः नानाविधपरिमलपत्रपुष्पं समर्पयामि ओम ಬ್ರಾಹ್ಮಣನ ಹೇಳ್ತಾರೆ ಇದು ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಅವರು ಕೋರಿದ ಇಷ್ಟಾರ್ಥಗಳನ್ನೆಲ್ಲ ಕೊಡುವಂಥದ್ದಾಗಿದೆ ಇದರಲ್ಲಿ ಇಂಥ ಅನುಗ್ರಹದಿಂದಲೇ ಧನ ಧಾನ್ಯಾನ್ಯ ಸಕಲ ಸಂಪತ್ತು ಉಂಟಾಗಿದೆ ಎಂದು ಹೇಳಲು ಕಟ್ಟಿಗೆ ಮಾರುವ ಅತ್ಯಂತ ಸಂತೋಷದಿಂದ ಆ ಸ್ವಾಮಿಯ ಪ್ರಸಾದವನ್ನು ರಚಿಸಿ ಜಲಪಾನ ಎಂದು ಮನಸ್ಸಿನಲ್ಲಿ ಧ್ಯಾನಿಸುತ್ತಾ ಹೊರೆಯನ್ನು ಹಂಚಿಕೊಂಡು ಆ ತಕ್ಷಣದಲ್ಲಿ ಬುದ್ಧಿವಂತರಾದ ಆನಂದದಿಂದ ಚೆನ್ನಾಗಿ ನಮಗೆ ಆವಾಗ ಹಂಗಾರು ಬರ್ತಲ್ಲ ನನ್ನ ಹೆಸರು ಇದು ನನ್ನ ಮನೆಯಲ್ಲಿ ಸೇರಿ ಬರಲ್ವಾ ಮತ್ತೆ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಗಳನ್ನು ಓಂ ವಿಶ್ವೇ ನಮಃ ವಿಶ್ವೇ ನಮಃ ವಿಶ್ವೇ ನಮಃ ಓಂ ಪಾರ್ವಶೋಂತಸ್ತರೇ ನಮಃ ದೇವಸದೇಮೇ ಧಿಯೋ ಯೋ ನಃ ಪ್ರಚೋದಯಾತ್ ಸತ್ಯಂ ತ್ರಿದಿನವರ್ಷಾಂಜಾಮ್ಯ ಅಮೃತವಸ್ಸು ಅಮರಸ್ತರ್ಮಷೇ ಓಂ ಪ್ರತಿ ದಿವಸವೂ ದೇವಾಲಯಕ್ಕೆ ಹೋಗಿ ದೇವತಾರಾಧನೆಯನ್ನು ಮಾಡಿ ಬ್ರಾಹ್ಮಣರಿಗೆ ದೈವವನ್ನು ಕೊಟ್ಟು ಸಂತೋಷಪಡಿಸಿದ್ದರು. ಒಂದು ಸಮಯದಲ್ಲಿ ಆತನ ಪತ್ನಿ ಭದ್ರಶೀಲೆಯ ಪತಿಯುಕ್ತರಾಗಿ ನದಿ ತೀರದಲ್ಲಿ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯನ್ನು ಮಾಡಿದರು. ಆ ಸಮಯದಲ್ಲಿ ಅಲ್ಲಿ ಒಬ್ಬ ಭಕ್ತನು ವ್ಯಾಪಾರಕ್ಕೋಸ್ಕರವಾಗಿ ಬಹುದ್ರವ್ಯಯುಕ್ತನಾಗಿ ಬಂದು ನಾವೆಯನ್ನು ದಡದಲ್ಲಿ ಬಿಟ್ಟು ರಾಜದರ್ಶನಾರ್ಥಿಯಾಗಿ ಬಂದು ವ್ರತವನ್ನು ಮಾಡುತ್ತಿರುವುದನ್ನು ಕಂಡು ವಿಜಯದಿಂದ ಮುಗಿದು ಎಲೆಯಲಾಗಲಿ ಭಕ್ತಿಯುಕ್ತವಾಗಿ ಮನಶುದ್ಧಿಯಿಂದ ನೀನು ಮಾಡುತ್ತಲಿರುವೆಯೇನು, ಆ ಸಮಸ್ತವನ್ನು ದಯೆಯಿಂದ ನಮಗೆ ಹೇಳಬೇಕು ಎನ್ನುತ್ತಾರೆ. ಆಗ ರಾಜನು ವ್ಯಾಪಾರಿಯೇ ಬಂಧುಗಳಿಂದ
ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯ ಪೂಜೆಯನ್ನು ಮಾಡುತ್ತಿರುವವರೆಲ್ಲರೂ ಇಲ್ಲಿ ರಾಜನಿಗೆ ನನಗೂ ಸಂತಾನವಿಲ್ಲದ ಕಾರಣ ಈ ವ್ರತ ಪ್ರಭಾವದಿಂದ ನಿಶ್ಚಯವಾಗಿ ಸಂತಾನ ಉಂಟಾಗುವುದೆಂದು ನಂಬಿದ್ದೇನೆ. ಹಾಗೆ ಈ ವ್ರತ ವಿಧಾನವನ್ನು ತಿಳಿಸಬೇಕೆಂದು ಕೋರಿ ರಾಜನಿಂದ ಆ ವಿಧಾನವನ್ನು ತಿಳಿದುಕೊಂಡು ವ್ಯಾಪಾರದಿಂದ ಹಿಂದಿರುಗಿ ಬಹು ಸಂತೋಷದಿಂದ ಮನೆಯನ್ನು ಸೇರಿ ಸಂತಾನಪ್ರದವಾಗಿರತಕ್ಕಂತಹ ಈ ವ್ರತ ಮಹಾತ್ಮೆ ಎಲ್ಲರೂ ತನ್ನ ಕೃತಿಗೆ ಹೇಳಿ ನಿಮಗೆ ಸಂತಾನ ಪ್ರಾಪ್ತಿಯಾದರೆ ಹಾಗೆ ಈ ವ್ರತವನ್ನು ತಪ್ಪದೆ ಮಾಡುವೆನು ಎಂದು ಹರಿಸಿಕೊಂಡರು. ಹೀಗಿರಲು ಒಂದು ದಿನ ಋತು ಸ್ನಾನವಾಗಿ ಲೀಲಾವತಿಯು ಪತಿಯೊಡನೆ ಸಂತೋಷಗೊಂಡಿರಲು ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಪ್ರಭಾವದಿಂದ ಆ ದಿನದಿಂದಲೇ ಗರ್ಭವನ್ನು ಧರಿಸಿ 10ನೇ ತಿಂಗಳಲ್ಲಿ ಪುತ್ರಿಕಾರತ್ನವನ್ನು ಪಡೆದಳು. ಶುಕ್ಲ ಪಕ್ಷದ ಚಂದ್ರನೋಪಾದಿಯಾಗಿ ಆ ಕನ್ಯಾಮಣಿ ವಿಜಯಕ್ಕೂ ವಿದ್ಯೆಯನ್ನು ಪಡೆಯುತ್ತಾ ಕಲಾವತಿ ಎಂದು ನಾಮಕರಣ ಮಾಡಲ್ಪಟ್ಟರು. ಆಗ ಲೀಲಾವತಿ ತನ್ನ ವಿದ್ಯೆಯನ್ನು ಕುರಿತು ಎಲೈ ಸ್ವಾಮಿಯ ಪೂರ್ವದಲ್ಲಿ ಸಂಕಲ್ಪಿಸಿರುವುದನ್ನು ಏತಕ್ಕಾಗಿ ಮಾಡಲಿಲ್ಲ ಎನ್ನಲಾಗಿ ವರ್ತಕನು ಮಗಳ ವಿವಾಹಕಾಲದಲ್ಲಿ ಮಾಡುವನು ಎಂದು ಸತಿಯನ್ನು ಸಮಾಧಾನಪಡಿಸಿ ವ್ಯಾಪಾರಕ್ಕಾಗಿ ಹೊರಡುವನು. ಕಲಾವತಿಯು ವಿವಾಹ ವಯಸ್ಕಳಾಗಲು ಮಗಳನ್ನು ನೋಡಿ ತನ್ನ ಆತರದಲ್ಲಿ ಆಲೋಚಿಸಿ ಅವಳ ಧರ್ಮ ಪದ್ಧತಿಯಂತೆ ಚಾರವನ್ನು ಕರೆದು ಜಾಗೃತಿಯಾಗಿ ಮಗಳ ವಿವಾಹಕ್ಕಾಗಿ ಅನುರೂಪನಾದಂತಹ ಅವನನ್ನು ಹುಡುಕಿಕೊಂಡು ಬರುವಂತೆ ಕಳುಹಿಸಿದನು. ಈ ರೀತಿಯಾಗಿ ಆರಿಸಲ್ಪಟ್ಟ ಚಾರರು ಕಾಂಚನವೆಂಬ ಪಟ್ಟಣದ ಒಬ್ಬ ವರ್ತಕ ಕುಮಾರನನ್ನು ಕರೆತಂದರು. ವಿನಾಢ್ಯನಾಗಿಯೋ ಸುಂದರನಾಗಿಯೋ ಬಲನಾಗಿಯೋ ಇರುವ ಆ ವರ್ತಕ ಕುಮಾರನನ್ನು ನೋಡಿ ಆನಂದಚಿತ್ತನಾಗಿ ಅವರಿಗೆ ತಮ್ಮ ಮಗಳನ್ನು ಧಾರಣೆಗೆ ಬಿಟ್ಟುಕೊಟ್ಟರು. ಧನಮದದಿಂದ ಕೂಡಿದ ವರ್ತಕನು ವ್ಯಾಪಾರದಲ್ಲಿ ವಿವಾಹವನ್ನು ಆಚರಿಸಲಿಲ್ಲ. ಇದರಿಂದ ಸ್ವಾಮಿಗೆ ಅವನಲ್ಲಿ ಕ್ರೋಧ ಉಂಟಾಯಿತು. ಆ ಬಳಿಕ ವ್ಯಾಪಾರದಲ್ಲಿ ಬುದ್ಧಿಶಾಲಿಯಾದ ಆ ವರ್ತಕನು ಕಾಲವಶದಿಂದ ಸ್ವಕರ್ಮ ವಶದಿಂದ ದರ್ಪಟ್ಟು ಅಳಿಯನ್ನು ಬಿಡಿ ವ್ಯಾಪಾರಕ್ಕಾಗಿ ಜಾಗೃತಿಯಿಂದ ಹೊರಟು ಸಮುದ್ರದ ದಡದಲ್ಲಿ ಮನೋಹರವಾದ ರತ್ನಸಾರ ಎಂಬ ಪಟ್ಟಣದ ಬಳಿ ಶ್ರೀಮಂತರಾದ ಅಳಿಯನೊಡನೆ ವ್ಯಾಪಾರವನ್ನು ಮಾಡುತ್ತಿದ್ದನು. ಒಂದು ದಿನ ರಮಣೀಯವಾದ ಆ ಪಟ್ಟಣದ ಒಡೆಯರಾದ ಚಂದ್ರಕೇತು ಎಂಬ ರಾಜೇಂದ್ರನ ಗೃಹವನ್ನು ಕುರಿತು ಈರುವರು ಹೋಗುತ್ತಿರಲು ಆ ಕಾಲದಲ್ಲಿ ಮಾಡಿದ ಪ್ರತಿಜ್ಞೆ ಬಳಿಕ ಆ ವರ್ತಕನನ್ನು ನೋಡಿ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯೊಬ್ಬರು ನಿಮಗೆ ಸಹಿಸಲು ಅಶಕ್ಯವಾದ ಬಹುದುಃಖ ಉಂಟಾಗಲಿ ಎಂದು ಶಾಪವನ್ನಿತ್ತರು. ಅದೇ ಸಮಯದಲ್ಲಿ ಕಳ್ಳರು ರಾಜದ್ರೋಹವನ್ನು ಅಪಹರಿಸಿ ಆ ವರ್ತಕರಿರುವ ಪ್ರದೇಶದ ಕಡೆಗೆ ಬರುತ್ತಿದ್ದರು. ಅಷ್ಟರಲ್ಲಿ ರಾಜಭಟರು ಕಳ್ಳರನ್ನು ಹುಡುಕುತ್ತಾ ಬರುತ್ತಿರುವುದನ್ನು ಕಂಡು ಈ ಚೋರರು ದ್ರವ್ಯವನ್ನು ಅಲ್ಲಿಯೇ ಬಿಟ್ಟು ಕನ್ಯಕಾಣದಂತೆ ಓಡಿ ಹೋದರು. ಆಗ ರಾಜಭಟರು ಈ ವರ್ತಕರ ಬಳಿ ಬಂದು ಅಲ್ಲಿ ರಾಜಧನವಿರುವುದನ್ನು ಕಂಡು ಇವರೇ ಚೋರರಿರಬೇಕು ಎಂದು ಅವರು ಈರುವರನ್ನು ಹಗ್ಗದಿಂದ ಕಟ್ಟಿ ಕಳ್ಳರು ಸಿಕ್ಕಿದರೆಂಬ ಸಂತೋಷದಿಂದ ಎಳೆಯುತ್ತಾ ರಾಜನ ಸಮೀಪ ಕರೆತಂದು ಪ್ರಭುವೇ ದ್ರವ್ಯ ಸಮೇತರಾದ ಇಬ್ಬರು ಕಳ್ಳರನ್ನು ಬಂಧಿಸಿರುತ್ತೇವೆ, ವಿಚಾರಿಸಿ ಶಿಕ್ಷೆಯನ್ನು ಅಪ್ಪಣೆಗೊಳಿಸಬೇಕೆಂಬುದಾಗಿ ಹೇಳಿದರು. ಬಳಿಕ ವರ್ತಕರಿರುವ ವಿಚಾರಣೆ ಇಲ್ಲದೇ ರಾಜಾಜ್ಞೆಯಂತೆ ಹಗ್ಗಗಳಿಂದ ಕಟ್ಟಲ್ಪಟ್ಟು ಕಾರಾಗೃಹದಲ್ಲಿ ಇಳಿಸಲ್ಪಟ್ಟರು. ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯ ಮಹಿಮೆಯಿಂದ ಇವರು ಮಾಡುವ ಮಾತುಗಳು ಯಾರಿಗೂ ಕೇಳಿಸುತ್ತಿರಲಿಲ್ಲ. ಚಂದ್ರಕೇತು ರಾಜನಿಂದ ಇವರಲ್ಲಿರುವ ಸಂಪತ್ತು ಗ್ರಹಿಸಲ್ಪಟ್ಟಿತು. ಅದಲ್ಲದೆ ಸ್ವಾಮಿಯ ಶಾಪದಿಂದ ಅವರ ಮನೆಗಳಲ್ಲಿ ಹೆಂಗಸರಿಗೆ ಬಹು ಹೆಸರು ಉಂಟಾಯಿತು. ಮನೆಯಲ್ಲಿದ್ದ ದ್ರವ್ಯವೆಲ್ಲವೂ ಕಳ್ಳರಿಂದ ಅಪಹರಿಸಲ್ಪಟ್ಟು ಆದಿ ವ್ಯಾಧಿಗಳಿಂದಲೂ ಹಸಿವು ವಾಯಾದಿಗಳಿಂದಲೂ ಅನ್ನ ಆಕಾಂಕ್ಷಿಗಳಾಗಿ ವರ್ತಕರ ಬಾಧೆಯರು ಆಹಾರಕ್ಕಾಗಿ ಮನೆಗಳನ್ನು ಸುತ್ತುತ್ತಿದ್ದರು. ಒಂದು ದಿನ ಕಲಾವತಿಯು ಹಸಿವಿನ ಬಾಧೆಯಿಂದ ಒಬ್ಬ ಬ್ರಾಹ್ಮಣನ ಮನೆಗೆ ಹೋಗಲು ಅಲ್ಲಿ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ವ್ರತವನ್ನು ಮಾಡುತ್ತಿದ್ದ. ಅವರನ್ನು ಕಂಡು ಪೂಜೆ ಆಗುವುದಿಗೂ ಅಲ್ಲಿ ಇದ್ದು ಸ್ವಾಮಿಗೆ ಹರಿಸಿಕೊಂಡು ಪ್ರಸಾದವನ್ನು ಭಕ್ಷಿಸಿ ರಾತ್ರಿಯನ್ನು ಕಳೆದು ತಮ್ಮ ಮನೆಗೆ ಸೇರಿದಳು. ತಾಯಿಯು ಕಲಾವತಿಯನ್ನು ಕಂಡು ಅತಿ ಪ್ರೀತಿಯಿಂದ ಮಗಳಿಗೆ ರಾತ್ರಿಯಲ್ಲಿದ್ದೆ ನಿನ್ನ ಮನಸ್ಸಿನಲ್ಲಿ ಇರುವುದು ಕೇಳಲು ಕಲಾವತಿ ಅಮ್ಮ ಒಬ್ಬ ಬ್ರಾಹ್ಮಣ ತನ್ನ ಮನೆಯಲ್ಲಿ ಇಷ್ಟಪಟ್ಟ ಸತ್ಯನಾರಾಯಣ ವ್ರತವನ್ನು ಮಾಡುತ್ತಿದ್ದನು, ಅದನ್ನು ನೋಡುತ್ತಿದ್ದೆನು ಎಂದು ಹೇಳಿದ ಮಗಳ ಮಾತನ್ನು ಕೇಳಿ ಆ ವ್ರತವನ್ನು ಮಾಡಲು ತಾನು ಯತ್ನಿಸಿ ಬಹು ಸಂತೋಷದೊಡನೆ ಬಂಧುಗಳಿಂದ ಕೂಡಿ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ವ್ರತವನ್ನು ಮಾಡಿ ಇದೇ ಸ್ವಾಮಿಯ ಎಲ್ಲ ಪತಿಯ ಸಕಲ ಅಪರಾಧವನ್ನು ಕ್ಷಮಿಸಿ ಆತನು ಅಯ್ಯನು ಜಾಗ್ರತೆಯಾಗಿ ಕ್ಷೇಮ ಹಿಂದಿರುಗಿ ಬರುವಂತೆ ಅನುಗ್ರಹಿಸಬೇಕು ಎಂದು ಬೇಡಿ ಪುರಾಣ ಸೂತನು ಗಮನಕಾರಿಗಳನ್ನು ಕುರಿತು ಆ ವೈಶ್ಯನು ಅಳಿಯನೊಡನೆ ಮಂಗಳ ಸ್ನಾನವನ್ನು ಮಾಡಿ ನಿತ್ಯ ಕರ್ಮಗಳನ್ನು ಪೂರೈಸಿ ಬ್ರಾಹ್ಮಣರಿಗೆ ಯಜ್ಞವನ್ನು ದಾನ ಮಾಡಿ ಸದ್ರಾಮವನ್ನು ತೆರಳಿದನು. ಸತ್ಯನಾರಾಯಣ
ಸನ್ಯಾಸಿಗಳಾಗಿ ಬಂದು ಎಲೆ ವಸ್ತುಗಳೇ ನಿನ್ನ ಹಣೆಯಲ್ಲಿರುವುದೇ ಎಂದು ಕೇಳಿದರು. ಘನ ಮತಾಂಧರಾದಂಥ ವರ್ತಕರು ಹೀಯಾಳಿಸಿದರು. ಆಶೀರ್ವಾದದಲ್ಲಿ ಸನ್ಯಾಸಿಗಳು ಮೇಲಕ್ಕೆ ಕೇಳಿದರು. ವರ್ತಕರು ಸ್ವಲ್ಪ ದೂರ ಪ್ರಯಾಣ ಮಾಡಿ ಸಮುದ್ರದ ದಡದಲ್ಲಿ ಸೇರಿದ ಮೇಲೆ ವಿಕೆಗಳನ್ನು ಪುನಃ ಅದನ್ನು ಹತ್ತಿದಾಗ ಅದರಲ್ಲಿರುವ ಎಲೆ ಬಳ್ಳಿಗಳನ್ನು ಕಂಡು ವರ್ತಕರು ದುಃಖದಿಂದ ಹಾಗೆ ಹೋದರು. ಪುನಃ ಏಕತ್ವನಾಗಿ ದ್ರವ್ಯ ಹೋದ ದುಃಖದಿಂದ ಪ್ರವಾಸಿಸುವವನನ್ನು ಕಂಡಾಗ ಪ್ರೇಮ ಏಕೆ ವ್ಯಕ್ತಪಡಿಸಿ ಸನ್ಯಾಸಿಯಿಂದ ದಾಟಪಡಲ್ಪಟ್ಟರು. ಆದ್ದರಿಂದ ಪದಾರ್ಥಗಳನ್ನು ಹೆಚ್ಚಾಗಿರುವುದು. ಆತನಿಗೆ ನಾವು ಶರಣಾಗತರಾದರೆ ನಮ್ಮ ಕಷ್ಟ ಪರಿಹಾರವಾಗುವುದೆಂದು ಅದೇ ಮಾತನ್ನು ಕೇಳಿ ಪುನಃ ಸನ್ಯಾಸಿಯು ಸಮೀಪಕ್ಕೆ ಹೋಗಿ ಭಕ್ತಿಯಿಂದ ನಮಸ್ಕಾರವನ್ನು ಮಾಡಿ ದಿನನಾಗಿ ಎಲೆಯ ಶಿಷ್ಟನೆ ನಿನ್ನೊಡನೆ ಯಾವ ಸಚಿವನಿಂದ ಹೇಳಲ್ಪಟ್ಟಿತೋ ಅಂತಹ ಅಪರಾಧವನ್ನು ಕ್ಷಮಿಸು ಎಂಬುದಾಗಿ ನಮಸ್ಕರಿಸಲು ಆ ವ್ಯಕ್ತಿಯು ದುಃಖಿಸುತ್ತಿರುವಾಗ ಅರ್ಥಗಳನ್ನು ನೋಡಿ ಪ್ರಸನ್ನನಾಗಿ ನಿಜ ರೂಪವನ್ನು ಹೋಗಿ ಎಲೆ ದುರ್ಬುದ್ಧಿ ನನ್ನ ಮಾತನ್ನು ಕೇಳು, ದುಃಖಿಸಬೇಡ, ನನ್ನನ್ನು ಪೂಜಿಸದೆ ಮತ್ತೆ ಆಗಿದ್ದಾಗಿ ನನ್ನಾಜ್ಯಂತೆ ಬಾಯಿಗಾಗಿ ನಿಂತುಕೊಳ್ಳುತ್ತಿರುವೆ ಎಂಬುದಾಗಿ ಭಗವದ್ ವಾಕ್ಯವನ್ನು ಕೇಳಿದ ವರ್ತಕನು ಸ್ತೋತ್ರವಾಗಲು ಕುರಿತರು. ಅದೇ ಸ್ವಾಮಿಯೇ ಬ್ರಹ್ಮಾತ್ಮಕದಲ್ಲಿರುವ ಆಶ್ಚರ್ಯಕರವಾದ ಗುಣಗಳನ್ನು ತಿಳಿಯದೆ ಮಾಯನ್ನು ಪೂಜರಾಗಿ ಹೋಗಿ ಮೂಢರಾದ ನಾಮವನ್ನು ತೋರ್ಕೊಂಡು ಎಂದು ಸಾಧ್ಯ. ವಿಶೇಷವಾಗಿ ನಿನ್ನ ಪೂಜೆ ಖಂಡಿತ ಮಾಡಬೇಕು. ನಮ್ಮನ್ನು ಕರುಣಿಸು, ಪೂರ್ವದಲ್ಲಿ ನಮ್ಮಿಂದ ಮಾಡಲ್ಪಟ್ಟ ಅಪರಾಧವನ್ನು ಕ್ಷಮಿಸಿ ನಮ್ಮನ್ನು ರಕ್ಷಿಸು ಎಂದು ಭಕ್ತಿಯಿಂದ ಪ್ರಾರ್ಥಿಸಲು ಸ್ವಾಮಿಯು ಅವರಿಗೆ ಅನೇಕ ವರಗಳನ್ನು ಪೂರ್ವ ಧರ್ಮವನ್ನು ಅನುಗ್ರಹಿಸಿ ಅಂತರ್ಧಾನ. ನಂತರ ವರ್ತಕರು ಹೊರಗಡೆ ತಿರುಗುವುದನ್ನು ಕಂಡು ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯ ದಯೆಯಿಂದ ನಮ್ಮ ಇಷ್ಟಾರ್ಥಗಳು ನೆರವೇರಿಸುವುದೆಂದು ಸ್ವಾಮಿಯಿಂದ ಸಂತೋಷಿತರಾಗಿ ಸಕಲ ಸಂಭ್ರಾತರೊಡನೆ ತಮ್ಮ ದೇಶದ ಸಮೀಪಕ್ಕೆ ಬಂದು ಅದೇ ಕುರಿತು ರತ್ನಪ್ರಯನ್ನು ನಮ್ಮ ದೇಶವು ಹೊಂದಿತು ಎಂದು ಹೇಳಿ ತಮ್ಮ ಆಗಮನದ ಸಮಾಚಾರವನ್ನು ಸೇವಕರ ಮುಖಾಂತರಕ್ಕೆ ಕಳುಹಿಸಿದರು. ಆ ದೂತರು ಪಟ್ಟಣವನ್ನು ಪ್ರವೇಶಿಸಿ ಸೇರಿ ಅಮ್ಮ ಅದೇನೊಡನೆ ನಿಮ್ಮ ಪತಿಯು ದ್ರವ್ಯಗಳಿಂದಲೂ ಬಂಧುಗಳಿಂದಲೂ ಕೂಡಿ ಪಟ್ಟಣದ ಕಡೆಗೆ ಬರುತ್ತಿದ್ದಾನೆ ಎಂಬ ಶುಭವಾದವನ್ನು ತಿಳಿಸಲು ಪತಿಪತಿಯಾದ ವರ್ತಕನ ಪತಿಯು ಸಂತೋಷದಿಂದ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಅವರನ್ನು ಪೂಜಿಸಿ ಮಗಳನ್ನು ಕುರಿತು ಮಗಳ ಪತಿಗಳ ದರ್ಶನಾರ್ಥವಾಗಿ ಶೀಘ್ರವಾಗಿ ಹೊರಡೋಣ ಸಿದ್ಧಳಾಗುವುದು ಹೇಳಲು ತಾಯಿಯ ಮಾತನ್ನು ಕೇಳಿ ಕಲಾವತಿಯು ಮಾಡುತ್ತಿದ್ದ ವೃತ್ತವನ್ನು ಮುಗಿಸಿ ಪ್ರಸಾದವನ್ನು ತಿನ್ನದೆ ಪತಿಯ ದರ್ಶನಾರ್ಥವಾಗಿ ತಾಯಿಯವರನ್ನು ತೆರಳಿದರು. ಇದರಿಂದ ಕೋಪಗೊಂಡು ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯು ಧನಯುಕ್ತವಾದ ಹಡಗಿನಲ್ಲಿ ಅವರ ಪತಿಯನ್ನು ಜಲದಲ್ಲಿ ಮುಳುಗಿಸಿದನು. ಬಳಿಕ ಕಲಾವತಿಯು ಪತಿಯನ್ನು ಕಾಣದ ದುಃಖದಿಂದ ಆಡುತ್ತಾ ಭೂಮಿಯನ್ನು ಬಿಟ್ಟರು. ತಾಯಿ ಲೀಲಾವತಿಯು ಮಗಳ ಅವಸ್ಥೆಯನ್ನು ನೋಡುತ್ತಾ ಕಂಡು ಆಡುತ್ತಾ ಪತಿಯೊಡನೆ ಹೊರಗಿನೊಳಗೆ ಇದ್ದಾಳೆ, ಅವನು ಹೇಗೆ ತಕ್ಷಣದಲ್ಲಿ ಮಾಯವಾದನು. ಇದೆಲ್ಲ ಅನಾಹುತವು ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಮಹಾತ್ಮೆಯಿಂದ ಉಂಟಾಗಿದೆ. ಆತನ ಮಹತ್ವ ತಿಳಿಯಲು ಯಾರಿಗೆ ತಾನೇ ಸಿಕ್ಕು ಎಂಬುದಾಗಿ ಹೇಳಿ ತನ್ನ ಮಗಳನ್ನು ಅಪ್ಪಳಿಸಿದರು. ಪತಿಯನ್ನು ಕಳೆದುಕೊಂಡು ಸ್ಥಿತಳಾದಂದಾಗ ಕಲಾವತಿಯು ತನ್ನ ಪತಿ ನಷ್ಟವಾದ್ದರಿಂದ ಯತೆಯಿಂದ ಪತಿಯ ಪಾಪಕೆಯನ್ನು ತೆಗೆದುಕೊಂಡು ಅದರ ಕೂಡ ಸಹಗಮನವನ್ನು ಮಾಡಬೇಕು ಎಂದು ನಿಶ್ಚಯಿಸಲು ಮಗಳ ಕಷ್ಟವನ್ನು ನೋಡಿದವನಾಗಿ ಆ ವಯಸ್ಸನ್ನು ಆತನ ಪತಿಯು ಶೋಕದಲ್ಲಿ ಸಂತಪ್ತರಾಗುವ ಆಲೋಚನೆ ಮಾಡುತ್ತಾ ಈ ಹೊರಗೆ ಅದೃಷ್ಟವಾಗಿ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣನೇ ಮಾಡಿದ್ದಾನೆ ಅಥವಾ ತಾನು ಆ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಮಾಯಾಪಾಶದಿಂದ ಭ್ರಾಂತರಾಗಿರುವನು ಯಾವುದೋ ಯೋಚಿಸಿ ಎಲ್ಲರ ಸಮಕ್ಷಮದಲ್ಲಿ ಆಪತ್ಪಾಂಧವರಾದಂತಹ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪೂಜೆಯನ್ನು ಮಾಡುತ್ತೇನೆ ಎಂಬ ಪ್ರಾರ್ಥನಾ ವಚನವನ್ನು ಹೇಳಿ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಗೆ ಪುನಃ ಭೂಮಿಯ ದೀರ್ಘದಂಡ ನಮಸ್ಕಾರವನ್ನು ಮಾಡಿ ಆಗ ದಿನಪಾಲಕರಾದಂತಹ ಸತ್ಯನಾರಾಯಣನು ಸಂತುಷ್ಟನಾದ. ತದನಂತರ ಸತ್ಯಪುತ್ರನಾದ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿಯ ಕೃಪೆಯಿಂದ ಆಕಾಶವನ್ನು ಎಂತೆಂದು ನೋಡಿ ಎಲೆವೇಶನೆಯವರು ತ್ಯಾಗ ಮಾಡಿ ನೋಡಲು ಬಂದಿದ್ದರಿಂದ ಆಕೆಯ ನಿತ್ಯವಾಗಿ ಪ್ರಸನ್ನಾಗಿದ್ದಾರೆ. ಇದಕ್ಕೋಸ್ಕರ ಮನೆಗೆ ಒಂದು ಸ್ವಲ್ಪವಾದರೆ ಪತಿಯನ್ನು ಹೊಂದುವರು ಎಂದು ನುಡಿಯಲು ಆಕಾಶವಾಣಿಯ ಈ ವಾಕ್ಯವನ್ನು ಕೇಳಿದ ರಾಗಿ ಅತಿ ತೊರೆಯಿಂದ ಸದ್ಯಕ್ಕೆ ಮಾಡಿ ಅಲ್ಲಿ ಪತಿಗಳನ್ನು ಕಂಡ ವಾಕ್ಯವು ಆನಂದದಿಂದ ಹೇಳಿದರೆ ಈಗ ಮನೆಗೆ ಹೋಗೋಣ ವಿಳಂಬ ಏರಿಕೆ ಮಾಡುತ್ತೀನಿ ಅನ್ನಲು ಮಗ ಮಾತಿನಿಂದ ಸಂತೋಷ ಉಂಟಾಯಿತು. ಅನಂತರ ಯಥಾವಿಧಿಯಿಂದ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ದೇವರ ಪೂಜೆಯನ್ನು ಈ ವರ್ಷಕಾಲದಲ್ಲಿ ಮಾಡುವಂತಹ ಈ ಪ್ರಕಾರವಾಗಿ ಆತನು ವಿಧಿಯುಕ್ತವಾಗಿ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ವ್ರತವನ್ನು ಆಚರಣೆ ಮಾಡಿ ಈ ಸಕಲ ವಸ್ತುಗಳನ್ನು ಅನುಭವಿಸಿ ನಂತರ ಸತ್ಯಲೋಕವನ್ನು ಹೊಂದಿದೆ ಎಂಬುದಾಗಿ ಸೂಚಕವಾಗಿ ನಿರೂಪಣೆ ಮಾಡಿದರು ಎಂಬುದಕ್ಕೆ ಓಂ ವಿಷ್ಣುವೇ ನಮಃ ವಿಷ್ಣುವೇ ನಮಃ ವಿಷ್ಣುವೇ
नारायणाय विद्महे ಸೂತಪುರಾಣಿಕ ಮತ್ತೆ ಹೇಳ್ತಾರೆ, ಎಲೆ ಜವನಗಾರಿ ಋಷಿಗಳಿಗ ಕೇಳಿ ನಾನು ನಿಮಗೆ ಎರಡನೆಯ ಸಲ ಇನ್ನೇ ಒಂದು ಇತಿಹಾಸವನ್ನು ಹೇಳಲು ಪೂರ್ವದಲ್ಲಿ ಅಂಗಪೇಯ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಪ್ರಸಾದ ತ್ಯಾಗ ಮಾಡಿದ್ದರಿಂದ ಅತಿ ದುಃಖವನ್ನು ಹೊಂದಿದರು. ಆತನ ಒಂದು ದಿನ ಅಂಗದಲ್ಲಿ ಭೇಟಿಯಾಗುತ್ತಾ ಆ ಮಧುಗಳನ್ನು ಸಂಹಾರ ಮಾಡಿಕೊಂಡು ನಗರದ ನಿರ್ವಾಹವನ್ನು ಒಳವಡಿಸಿದ ಸಮಯದಲ್ಲಿ ಬಂದು ನಿಂತನು. ಅಲ್ಲಿ ಗೋಪಾಲಕರು ತಮ್ಮ ಬಂಧುಗಳಿಂದ ಕೂಡಿ ನಕ್ಷತ್ರವರಾದ ರಾಯಿ ಭಕ್ತಿಯುಕ್ತ ಅಷ್ಟರಾಗಿ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ಪೂಜೆಯನ್ನು ಮಾಡುತ್ತಿದ್ದರು. ಇದನ್ನು ನೋಡಿದಂಥ ರಾಜನು ಅಹಂಕಾರದಿಂದ ಅಲ್ಲಿಗೆ ಹೋಗಲು ಇಲ್ಲ ಮತ್ತು ಆ ಸತ್ಯನಾರಾಯಣನ ಕುರಿತು ನಮಸ್ಕಾರವನ್ನು ಮಾಡಲಿಲ್ಲ. ಆದರೂ ಸಮಸ್ತ ಗೋಪಾಲಕರೆಲ್ಲರೂ ಶ್ರೀ ಸತ್ಯನಾರಾಯಣ ಪೂಜೆಯ ಪ್ರಸಾದವನ್ನು ರಾಜನಿಗೆ ನೀಡಲು ರಾಜನು ಪ್ರಸಾದ ಪರಿತ್ಯಾಗವನ್ನು ಮಾಡಿದ. ಆ ಕಾರಣದಿಂದಾಗಿ ಹೊಂದಿದನು. ಆ ರಾಜನ ಮೂರು ಮಕ್ಕಳು ಧನಧಾನ್ಯಗಳ ವಯಸ್ಸರು ಎಲ್ಲರೂ ನಾಶವಾಯಿತು. ಆಗ ರಾಜನು ಕೆಲವರು ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪ್ರಸಾದ ತ್ಯಾಗ ಮಾಡಿದ್ದರಿಂದ ನಷ್ಟ ಆಗಿರಬಹುದು. ಆದ್ದರಿಂದ ಯಾವ ಸ್ಥಳದಲ್ಲಿ ಸತ್ಯದೇವರ ಪೂಜೆ ಆಯಿತೋ ಆ ಸ್ಥಳದಲ್ಲಿ ಪುನಃ ಹೋಗಿ ಗೋಪಾಲಕರ ಸಹಿತನಾಗಿ ಭಕ್ತಿ ಮತ್ತು ಶ್ರದ್ಧಾಯುತನಾಗಿ ಯಥಾವಿಧಿಯಿಂದ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪೂಜೆಯನ್ನು ಮಾಡಿದನು. ನಂತರ ಆ ರಾಜನು ಸತ್ಯನಾರಾಯಣ ದೇವರ ಧನಧಾನ್ಯ ಪುತ್ರ ಪೌತ್ರಾದಿ ಐಶ್ವರ್ಯವನ್ನು ಹೊಂದಿದ್ದು ಇಹಲೋಕದಲ್ಲಿ ಈ ಪ್ರಕಾರವಾಗಿ ಪರಮದುರ್ಲಭವಾದ ಈ ವ್ರತವನ್ನು ಯಾರು ಮಾಡುತ್ತಾರೋ ಅವರಿಗೆ ಸತ್ಯನಾರಾಯಣ ದೇವರ ಪ್ರಸಾದದಿಂದ ಧನಧಾನ್ಯ ಪ್ರಸಾದ ಪ್ರಾಪ್ತವಾಗುತ್ತದೆ. ಮತ್ತು ಯಾವ ಸತ್ಯನಾಗಿರುತ್ತಾನೋ ಅದರಿಂದ ಧನಪ್ರಾಪ್ತಿ ಆಗುತ್ತದೆ. ಆದ್ದರಿಂದ ಅವನು ಎಲ್ಲ ಕಷ್ಟಗಳಿಂದ ಮುಕ್ತನಾಗುತ್ತಾನೆ. ಯಾವ ಮನುಷ್ಯನು ಭೀತಿ ಹೊಂದಿರುತ್ತಾನೋ ಆತನು ಭಯದಿಂದ ಮುಕ್ತನಾಗುತ್ತಾನೆ. ಅವರುಗಳು ಇಹಲೋಕದಲ್ಲಿ ಸಂತೋಷವನ್ನು ಅನುಭವಿಸಿದಂತೆ ಕಳೆದುಕೊಂಡು ಹೊಂದುತ್ತಾರೆ. ಇದು ಸತ್ಯ ಎನ್ನುತ್ತಾರೆ. ಮತ್ತೆ ಭೂತ ಮಹಾತ್ಮರು ಹೇಳುತ್ತಾರೆ, ಈ ಪ್ರಕಾರವಾಗಿ ಸತ್ಯನಾರಾಯಣ ದೇವರ ವ್ರತವನ್ನು ನಾನು ಪ್ರಕಾರ ಮಾಡಿರುತ್ತೇನೆ. ಈ ವ್ರತವನ್ನು ಮಾಡಿದ್ದಾದರೆ ಮನುಷ್ಯರು ಸಂಪೂರ್ಣ ದುಃಖದ ದಶೆಯಿಂದ ಸತ್ಯವಾಗಿಯೂ ಮುಕ್ತರಾಗುತ್ತಾರೆ. ಕಲಿಯುಗದಲ್ಲಿ ಸತ್ಯನಾರಾಯಣ ಪೂಜೆ ವಿಶೇಷವಾಗಿ ಕೋಟಿ ಕಾಲವೆಂದು ಹೇಳುತ್ತಾರೆ, ಇನ್ನು ಕೆಲವರು ಸತ್ಯದೇವರು ಎನ್ನುತ್ತಾರೆ. ಹೀಗೆ ನಾನಾ ಪ್ರಕಾರವಾದ ರೂಪಗಳನ್ನು ಮಾಡಿ ಸಕಲ ಶ್ರದ್ಧಾಭಕ್ತರಾದ ಭಕ್ತರಿಗೆ ಈ ಪದವನ್ನು ಕೊಡುತ್ತಾರೆ. ಹೀಗೆ ಸನಾತನನಾದಂತಹ ಭಗವಂತನು ಈ ಕಲಿಯುಗದಲ್ಲಿ ಸತ್ಯನಾರಾಯಣ ರೂಪವನ್ನು ಧರಿಸಿರುತ್ತಾನೆ ಎಂದು ಉತ್ತರ ಹೇಳುತ್ತಾರೆ. ಮುನಿಗಳೇ ಯಾರು ಈ ಸತ್ಯನಾರಾಯಣ ಸ್ವಾಮಿ ವ್ರತವನ್ನು ದಿನವೂ ಶ್ರಮ ಮಾಡುತ್ತಾರೋ ಅಥವಾ ಪ್ರಕರಣ ಮಾಡುತ್ತಾರೋ ಅಂತ ಅವರ ಸಮಸ್ತವಾದ ದುಃಖವು ಸತ್ಯದೇವರ ಪ್ರಸಾದದಿಂದ ನಾಶ ಹೊಂದುತ್ತದೆ ಮತ್ತು ಅವರು ಸುಖದಿಂದ ಇರುತ್ತಾರೆ. ಇದರಲ್ಲಿ ಸಂಶಯವಿಲ್ಲ ಎಂಬುದಾಗಿ ಶೂದ್ರ ಪ್ರಾಣಿಕರು ಶಿವನಕಾದಿಗಳಿಗೆ ಹೇಳಿದರು ಎಂಬರಿಗೆ 5ನೇ ಅಧ್ಯಾಯವು ಮುಗಿದು ಪಂಚಮೇ ವೇದ್ಯಂ ಧೂಪದೀಪನೇ ಓಂ ವನಸ್ಪತಿ
स्थलशुद्धिं कल्पयामि आत्मशुद्धिं कल्पयामि सर्वशुद्धिं च करिष्ये नीराञ्जनार्थे कर्पूर महामङ्गल नीराञ्जनं च करिष्ये सूत्रो जायते चन्द्रमा मनसो
निराजनार्थे छत्रं सामरं च करिष्ये ओम सत्यनारायण स्वामिने नमः छत्रं समर्पयामि चामरं बीसयामि सूर्यध्वजं दर्शयामि चन्द्रदशं दर्पणं विजयस्तंभं मयूर समस्त राजोपचार वेदोपचार मंत्रोपचारान् अक्षरान् समर्पयामि नीलाञ्जनार्थे कर्पूर नीलाञ्जनम् ज्येष्ठराजं ब्रह्मणस्पद आनश्यण्वन्नविवेशितसादनम् ॐ श्री सत्यनारायण स्वामिने नमः ॐ यद्भक्तयां भक्तियुक्तेन पत्रं पुष्पं फलं जपं निवेदितं मगानैवेद्यं तद्गृहानुभाम्बय मन्त्रहीनं ग्रहहीनं भक्तिनं जनार्दनः यत्पूजनमया देवो परिपूर्णं तस्सदे अमोघं पुण्डरीकाक्षं नरसिंहं नित्यासनं ऋषिकेशं जगन्नाथं वागीशं वरदायं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनातीतं जानकी वल्लभं हरिं प्रणमामि सदा भक्त्या नारायणमदम्बरं दुर्गमे विषमे घोरे शत्रुभिः परिपीडिते सर्वेषु तदानिष्टपे च नामये नामि सङ्कीर्तेक्षितबलाभ्यात् सत्यनारायणं देवं वन्दे अहं कामदं प्रभुं लीलाविदं विश्वं येन तस्मै नमो नमः ॐ पल्लाण्ड पल्लाण्ड पल्लायिरत्ताण्ड पल्लावायिरत्ताण्ड पलवोडि नूरायिरं मल्लाण्ड दिन्दोल मणिवण्णा இகும் செவ்வடி தருகாவுக்கு அடியோ மூடும் நின்றியும் திரிவின்றியும் பல்லாண்டு உன் வடிவார் உன் மலர் மால்கின்ற மங்கையும் பல்லாண்டு வடிவார் ஜோதி வடரையும் சுடராளியும் சக்கரமும் பல்லாண்டு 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 கூறுதுமே ஓம் யோ வேதாந்தோ சுரப்ரோக்தோ வேதாந்தேத பிரதிஷ்டிதக தஸ்ஸ பிரசன்னலீனஸ்ஸ பரஸ்வ மகேஸ்வரக
मांगामगामाय मग्यम कामेश्वरो वै शरणो ददातो कुबेराय वै शरणाय मगाराजाय ते नमः पर्याप्यानन्दरायाय सर्वसमुद्रात्रे उत्तमर्वोदे सर्वस्याब्दे सर्वस्य सिद्धे सर्वमेव तेनाप्नोति सर्वं जगति यो वेदान्तो समश्रोक्तो वेदान्ते तत्प्रतिष्ठितः तस्य प्रसन्नलीलस्य परस्वमगेश्वरः ओम श्री सत्यनारायण महास्वामिने नमः वेदोत्तमपुष्पं समर्पयामि स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन महिमैषकाय को ब्राह्मणेभ्यः सुमस्त नित्यं लोकाः समस्तां क्षीणो भवन्तु काले वर्षति वर्जन्यां प्रविशाशालिनीं दोषोऽयं सुखविदां सच्चना सद्विद्मयः आपुत्राणां पुत्राणां सद्पुत्राणां सद्भोक्तृणः अदानां सदा सन्तु जीवन्तु सदां सर्वजन क्षीणो भवन्तु समस्यान् फलानि भवन्तु कायेन वाचा मनसेन्द्रियेण वा बुद्ध्यात्मा वा प्रकृते स्वबोधं करोमि सर्वं परस्मै नारायणाय समर्पयामि तत्सदे ब्रह्मार्पणमस्तु अद्यानो देव सविता विद्यानि देव सविता परश्वेत् भद्रं तन्माश्व तरेकरं कौजे परमेकं स्वर्णेन जां कामणसावापराधं विविधं मगविधं वा समस्वजय गरणाप्ते मगामाये निसंगो ओम पूजाकाले जपकाले मंत्रतंत्र सर्ववर्णाक्षर सर्वोपराशुद्धार्थं नाम तजपहुंसि अच्युतानन्दाय गोविन्दाय महाच्युतानन्दाय गोविन्दाय महा अच्युतानन्दाय गोविन्दाय नारायणाय नमः कल्पसिद्धिरस्तु अकालमद्गरं सर्वे अनिगं सर्वदोषं विष्णु आलगं विष्णु दिव्योवर्तम शातलं समसिद्ध देवी पूजा प्रसादं मिस्त्र मूलाधार मध्य सदल पद्मसिदाय भगवान